कृष्ण प्रेष्ठाय भूतले श्रीमते भक्ति वेदांत स्वामिन् इति नामिने। नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेषा शून्यवादी पाश्चात्य देशतारिणे। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे। हरे कृष्ण हरे कृष्ण कृष्ण कृष्णा कृष्ण कृष्णा हरे कृष्णा हरे, हरे राम हरे राम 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 हरे हरे। हरे हरे कृष्ण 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 हरे कृष्ण कृष्ण हरे हरे, हरे हरे राम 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 हरे हरे। हरे हरे कृष्ण। कृष्ण हरे हरे। उर्दू गीता गीता महात्म्य by Shri Adi Shankaracharya. Hare Krishna. All glories to the cyclic succession, our founder Acharya, His Divine Grace A.C. Bhaktivedanta Swami Srila Prabhupada, His Holiness Jai Pataka Swami Guru Maharaj, and our temple president, His Grace Sri Namanishtadas Prabhu. Hare Krishna. Text. गीता शास्त्रम् इदं पुण्यं यः पठेत् प्रयतः पुमान् विष्णु पदम् अवाप्नोति भयशोकादिवर्जितः. One who with a regulated mind recites with devotion the Bhagavad Gita scripture, which is the bestower of all virtue, will attain to a holy abode such as Vaikuntha, the residence of Lord Vishnu, which is always free from the mundane qualities based on fear and lamentation. गीताधान्यनशीलस्य प्राणायामपरस्य च नैव सन्ति हि पापानि पूर्वजन्मकृतानि च. If one reads Bhagavad Gita very sincerely and with all seriousness, then by the grace of the Lord, the reactions of his past misdeeds will not act upon him. मलिने मोचनं पुंसां जलस्नानं दिने दिने Sakrit-gītāmrita-snānam samsāra-malanāshanam. One may cleanse himself daily by taking a bath in water. But if one takes a bath even once in the sacred Ganges water of Bhagavad Gita, for him the dirt of material life is altogether vanquished. Gita Sugita Kartavya Kimmanye Shastra Vistaraihi Yasvayam Padmanabhasya Mukha Padmad Vinashrita. Because Bhagavad Gita is spoken by the Supreme Personality of Godhead, one need not read any other Vedic literature. One need only attentively and regularly hear and read Bhagavad Gita. In the present age, people are so absorbed in mundane activities that it's not possible for them to read all the Vedic literatures. But this is not necessary. This one book, Bhagavad Gita, will suffice because it is the essence of all Vedic literature and especially it's spoken by the Supreme Personality of Godhead. Bharatamrit sarvasvam Vishnu Vaktrad Vinashritam Gita Gangodakam Pitva Punarjanmana Vidyate. By drinking the Ganges water of the Gita, the divine quintessence of the Mahabharata emanating from the holy lotus mouth of Lord Vishnu, one will never take rebirth in the material world again. In other words, by devotionally reciting the Gita, the cycle of birth and death is terminated. सर्वोपनिषदो घावो दोग्ध गोपालनन्दनः पार्थो वत्स सुधीर्भोक्ता दुग्धं गीतामृतं महत्. All the Upanishads are like a cow, and the milker of the cow is Lord Shri Krishna, the son of Nanda. Arjuna is the calf, the beautiful nectar of the Gita is the milk, and the fortunate devotees of fine theistic intellect are the drinkers and enjoyers of this milk. एकं शास्त्रं देवकी पुत्र गीतम् एको देवो देवकी पुत्र एव एको मन्त्रस्तस्य नामानि यानि कर्माप्येकं तस्य देवस्य सेव. There need be only one holy scripture, the divine Gita sung by the Lord Shri Krishna,
the only worshipable Lord, Lord Shri Krishna, the only mantra, his holy names, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. And that only one duty, devotional service unto that supreme worshipable Lord, Shri Krishna. Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama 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 Hare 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 Krishna Hare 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 Krishna, Hare Krishna Krishna, Hare Hare Rama Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare Hare, Hare Hare Krishna Krishna, Hare Hare Krishna, Krishna Hare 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 Hare, Hare Hare Rama, Rama Hare Hare Rama, Rama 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 Hare Rama Hare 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 Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare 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 Rama, Hare Rama Rama, Rama Rama Hare Hare Rama Rama, Hare Hare. Hare Krishna Mataji. Hare Krishna. Shall I start? Prabhuji. Yes, Prabhuji. Can you raise your hand, digital hand? Okay, Not okay. able to. I'm ready. I'm ready. Okay, I'll start. Okay. Okay, Prabhuji, you can Okay. start. Yes, Hare Krishna. Hare Krishna. Om Shri Paramatmane Namaha. Srimad Bhagavad Gita Atha Pratamodhyayah Arjuna Vishada Yoga Dhritarashtra Uvacha Dharma Kshetre Kurukshetre Samaveta Mamaka Pandavaschaiva Kimakurvata Sanjaya Uvacha Drushtva tu Pandavanikam Yodan Duryodhanastada Acharyamupasangamya Raja Vachanamabravit Pasyaitam Panduputranam Acharamatim Chamom Yodan Drupada Tava Shishyena Dhimata Atra Shura Maheshwasa Bhimarjuna Samayudhi Yudhano Virathachad Drupadascha Maharatah Drishtaketuschekitanak काशीराजश्च वीर्यवान् पुरजित् कुन्तिभोजश्च शैभ्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्त उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः अस्माकं तु विशिष्टाये तानि बोधद्विजोत्तमा नायका मम सैन्यस्य सैन्यार्थं तान् ब्रवीमि ते भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च अन्ये च बहवः शूरा मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं तिदमीतेषां बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य साञ्छनयन् हर्षं पुरुरथ पितामहः सिंहनादं विनिज्योच्छैः शङ्खं दद्मौ प्रतापवान् ततः शङ्काश्च भैर्यश्च प्रणवानकगोमुखाः स शिवाप्यन् हन्त सशब्दस्तु मुलोऽभवत् ततः श्वेतैर्हयैर्युक्ते महति सैन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदद्मतुः पाञ्चजन्यं ऋषिकेशो देवदत्तं धनञ्जयः
पौण्ड्रं दद्मो महाशङ्कं भीमकर्मावृकोदरः अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलस्य देवश्च सुघोषमणिपुष्पकौ काश्यश्च परमेश्वासश्च शिखण्डी च महारथः दृष्टद्युम्नो विराटश्च सात्यकिश्चापराजितः द्रुपदो द्रौपदेयश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहुश्च शङ्खान् दद्मुः पृथक् पृथक् सघोषो धार्तराष्ट्राणां हृदयानि व्यधारयत् नभश्च पृथिवीं चैव तुमुलोऽभ्यनुनादयन् अतो व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्ति शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यम् इदमाहमहीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयामीच्युत यावदेता निरीक्ष्येऽहं योद्धुकामानवस्थितान् कैर्मया स योद्धव्यम् अस्मिन् रणसमुद्यमे योऽस्माननवेक्षेऽहं य एतेऽत्र समागताः धार्तराष्ट्रस्य दुर्बुद्धिर्युद्धे प्रियचिकीर्षवः संजय उवाच एवमुक्तो ऋषिकेशो गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्येतान् समवेतान् कुरूनिति तत्र पश्य स्थितान् पार्थ पितॄनतं पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तथा श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धून् नमस्कृतान् कृपया परयाविष्टो विषीदन्निदमब्रवीत् अर्जुन उवाच दृष्ट्वेवं सजनं कृष्ण युष्मं समुपस्थितं सीदन्ति मम गात्राणि मुखैः च परिशुष्यते वेपत्तुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं संस्कृते हस्तात् त्वक्चैव परिदह्यते न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किन्नो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषामर्थकाङ्क्षितन्नो राज्यं भोगसुखानि च त इमेव स्थिता युद्धे प्राणास्त्यक्त्वा धनानि च आचार्यपितरपुत्रस्तथैव च पितामहाः मातुलाः श्वशुराः पौत्राः शालासम्बन्धिनस्तथा एतान् हन्तुमिच्छामि ज्ञतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतो किन्नु मही कृते निहत्य धार्तराष्ट्रान् का प्रीतिः स्यात् जनार्दन पापमेवाश्रयेदस्मान् तत्त्वैतान् तत इनः तस्मान्नार्हवयं हन्तुं धार्तराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं हत्वा सुखिनः स्याम माधव यद्यप्येते न पश्यन्ति लोभोपहत चेतसः कुलक्षयकृतं दोषं
मित्रद्रोहे च पातकम् कथं न ज्ञेयमस्माभिः पापादस्मान् निवर्तितुं कुलक्षये कृतं दोषं प्रपश्यद्भिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्म सनातनाः धर्मे नष्टे कुलं कृत्स्नम् अधर्मोऽभिभवत्युत अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णसङ्करः संकरो नरकायैव कुलज्ञानं कुलस्य च पतन्ति पितरो ह्येषां लुप्तपिण्डोदकक्रियाः दोषैरेते कुलज्ञानां वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्मा कुलधर्माश्च शाश्वताः उत्सन्नकुलधर्माणां मनुष्याणै जनार्दन नरके नियतं वासु भवतीत्यनुशुश्रुमा औबत महत्पापं कर्तुं व्यवसिता वयं यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यताः यदि मामप्रतीकारम् अशस्त्रं शस्त्रपाणयः धर्तराष्ट्रारणे हन्युस्तन्मे क्षेमतरं भवेत् संजय उवाच एवमुक्त्वा अर्जुनः साङ्ख्ये ततोपस्थ उपाविशत् विसृज्य सशरं चापं शोकसंविघ्नमानसः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः। हरे हरे कृष्ण कृष्ण हरे हरे कृष्ण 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 हरे कृष्ण कृष्ण हरे हरे राम हरे हरे कृष्ण हरे कृष्ण राम राम हरे राम हरे राम हरे कृष्ण कृष्ण हरे कृष्ण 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 हरे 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 राम हरे राम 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 हरे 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 राम राम हरे राम कृष्ण हरे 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 राम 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 हरे कृष्ण हरे कृष्णा। श्री प्रभुपाद की जय। ओम नमो भगवते वासुदेवाय। श्रीमद् भगवद गीता अथ द्वितीयोऽध्याय। संजय उवाच तं तथा कृपयाविष्टम् अश्रुपूर्णकुलेक्षणं विषीदन्तीमिदं वाक्यम् उवाच मधुसूदन। श्रीभगवानुवाच कुतस्तवा कशलमिदं विस्मयसमुपस्थितम् आनार्य जुष्टम् अस्वर्ग्यम् अकीर्तिकर्मार्जुनम् क्लेयं मा स्मङ्गम पार्थ नेत्ययुपाप्यदते शूद्रं हृदय दौर्बल्यं त्यक्त्वा तिष्ठं परन्तपम्। अर्जुनोवाच कथं भीष्ममहं संख्यं द्रोणं च मधुसूदन ईशुभिः प्रतियोत्स्यामि पूजार्हार्वरिसूदन गुरून् हत्वा हि महानुभावन् श्रेयो भोक्तुं भेक्ष्यामि लोके स्वार्थकामास्तु गुरोनिहेव भुञ्जीं भोगानुर्विन्ददिक्तान् न चेदिदं प्रसन्नो गर्यो यद्वा जयं याति वानुजेयु ज्ञानेवाच्मानजिजिं दिशां सेवावस्थिता प्रमोक्य धातरात् पार्थान्यदोषोपहत स्वभाव पृच्छामि त्वां धर्मसम्मूढचेत यच्चेन यादीशितं ब्रूहि तन्मे शिष्यस्तेऽहं शाधि मां त्वं प्रपन्नम् न हि पश्यामि ममाधुनुपादं यच्छोकमुषोऽनुमिन्द्रियाणाम् अवाप्यं भूमाप्सं गन्धं राज्यं सुरामणि चाधिपत्यं। सञ्जय उवाच एवमुक्ता ऋषिकेशं गुणाकेश परन्तपं न योत्स इति गोविन्दम् उक्त्वा तृणीम्बुवोत्थम् तमुवाच ऋषिकेश प्रसन्नीं भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदं वच। श्रीभगवानुवाच
असोचान्वसोचस्तं प्रज्ञावादांश भाषते गतासु न गताशुञ्चं नानुशोचन्ति पण्डिता न तेवाहं जातु नासं तं न त्वं नेमे जनाधिपा न चैव न भविष्यामः सर्वे वयमत परम देहिनो स्मृता देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्तिर् धीरत्रस्त न मुह्यति मात्र स्पर्शु कान्तेय शीतोष्ण सुख दुःख कदा आगामापायनो नित्या तान्ते तिक्षस्व भारत यं हि न व्यवस्थन्ते पुरुषं पुरुषर्वश समदुःखं सुखं धीरं सोमवत्वाय कल्पते नासतो विद्यते भावो नाभावो विद्यते सत उभयोरपि द्रष्टं तत्त्वयोऽन्तस्व चिर्वि अविनाशीं तु त्वद्विधि येन सर्वमिदं ततं विनाशोऽयं व्यं व्यस्यास्य न कश्चित्तुमर्हसि अन्तवन्त इमे देहा नित्ययुक्तशारीरिणः अनाशिनो प्रमेयस्य तस्माद्धूतस्व भारत य एनं वेत्ति हन्तारं यश्चैनं मन्यते हतम् उभोतो न विजानीतो नायं हन्ति न हन्यते न जायते म्रियते वा कदाचिन् नायं भूत्वा भवित्वा वा न भूयः अजो नित्य शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे वेदा विनाशिनं नित्यं य एनवम् वयं कथं स पुरुषं पार्थं कं घातयन्ति हन्ति कं वांसांसि जीर्णानि यथा विहाय नवानि ग्रहाणि नरोपराणि तथा शरीराणि विहाय जीर्णा नन्यानि संयाति नवानि देहि देहि नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावक न चैनं क्लेदं तापो न शोषयति मारुत अच्छेदोऽयं दाहोऽयं न क्लेदो शोष एव च नित्य सर्वगतस्थाणु अचलोऽयं सनातनः अव्यक्तोऽमयचिन्त्योऽयम् अविकार्योऽयमुच्यते तस्मादेव विदुत्तेनं नानुशोचतुमर्हसि अथ चैनं नित्यजातं नित्यवामन्यते मृतं तथापि त्वं महाबाहो नैव शोचति मर्हसि जातस्य हि ध्रुवो मृत्यु ध्रुवं जन्म मृतस्य च तस्मात् परिहार्थेय न तं शोचितुमर्हसि अव्यक्ततादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तनिधान् नान्ये तत्र का परिदेवनाम् आश्चर्यपर्व पश्यति कश्चिदेनम् आश्चर्यवत्प्रीति तथैव चान्यम् आश्चर्यवचनेन मन्यं शृणोति श्रुत्वाप्यनं वेद न चैव पश्यति देहि नित्यमवध्यानं देहे सर्वस्व भारत तस्मात् सर्वाणि भूतानि न तं शोचितुमर्हसि सर्वधर्मपिञ्चाक्षें न विकम्पितुमर्हसि धर्माद्वितीयुक्ताशेन्यन्य क्षत्रियस्य न विद्यते यच्चाय चोपपन्नं सर्गद्वारं तथाव्रतं सुखिनं क्षत्रिया पार्थ लभन्ते युद्धमीदृशम् अथ चेत्त्वामिमं धर्मं सङ्ग्रामं न करिष्यसि ततः सर्वधर्मकीर्ति च हित्वा पापमवाप्स्यसि अकीर्ति चापि भूतानि कथयिष्यन्ति ते व्याप्यमम् सम्भावितस्य चाकीर्ति मरणादितिरिच्यते भूयाद्रुणापुरन्तकं मनस्यन्ते त्वां महारथा येषां च त्वं बहुमतो भूत्वा यायसि लाघवम् अवाच्य वादांश बहुनं वदिष्यन्ति तवाहिता निन्दतस्व सामर्थ्य ततो दुःखतरं नु किम् हरे कृष्ण Hare Krishna, Mataji. Bandana Singh. Mataji is there. Bandana Singh. I think she's not there. Not there, I think, Mataji. She is there? No, I didn't see her. Okay, I will continue, Mataji. Hare Krishna. Mataji.
हतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसे महीं तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः सुखदुःखे समे कृत्वा लाभालाभौ जयाजयौ ततो युद्धाय युज्यस्व नैवं पापम् अवाप्स्यसि एषर्ते विहिता सांख्ये बुद्धिर्योगे त्विमां शृणु बुद्ध्या युक्तो यया पार्थ कर्मबन्धं प्रहास्यसि नेहाभिक्रमनाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पम् अप्यस्य धर्मस्य त्रायते महतो भयान् व्यवसायात्मिका बुद्धिः एकेह कुरु नन्दन बहुशाखायनन्ताश्च बुद्ध्यो व्यवसायिना यामीमं पुष्पितां वाचं प्रवद्यन्त्य विपश्चितः वेदवादरता पार्थ नान्यदस्तीति वादिनः Hare Krishna Mataji. Hare Krishna Swati Mataji. Hare Krishna. Bhogeshwarya prasaktanam tayapahritchetasam vyavasayatma buddhihi samadhau na vidhiyate त्रैगुण्य विषया वेदाः निष्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थः निर्योगक्षेम आत्मवान् यावान् अर्थ उदपाने सर्वत्र सम्प्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूः मा ते सङ्गोऽस्त्व कर्मणि योगस्तः कुरु कर्माणि सङ्गं त्यक्त्वा जनार्दन सिद्ध्य सिद्ध्यो समो भूत्वा समत्वं योग उच्यते द्यूरेण ह्यवरं कर्म बुद्धियोगात् धनञ्जय बुद्धः शरणम् अन्विच्छ कृपणा फलहेतवः बुद्धियुक्तो जहातीह युवे सुकृत दुष्कृते तस्माद् योगाय युज्यस्व योगकर्मसु कौशलम् कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्धविनिर्मुक्ताः पदं गच्छन्त्यनामयम् यदा ते मोहकलिलं बुद्धिर्व्यतितरिष्यति तदा गन्तासि निर्वेदं श्रोतयस्य श्रुतस्य च श्रुतिविप्रतिपन्ना ते यदा स्यास्ति निश्चल समाधावचला बुद्धिः तदा योगम् अवाप्स्यसि अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधिस्तस्य केशव स्थितद्धि किं प्रभासेथ किम् आसीत व्रजेत किम् श्रीभगवानुवाच प्रजहाति यदा कामान् सर्वान् पार्थमनोगतान् आत्मन्येवात्मनः स्थितप्रज्ञस्तदोच्यते दुःखेष्वनुद्विग्नमनाः सुखेषु विगतस्पृहः वीतरागभयक्रोधः स्थितधीर्मुनिरुच्यते यः सर्वत्रानभिस्नेहः तत्तत्प्राप्य शुभाशुभम् नाभिनन्दन्ति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता
यथा संहरते छायं कूर्मो नाङ्गीव सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते यततो ह्यपि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः तानि सर्वाणि संयम्य युक्तासीत मत्परः वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतोऽप्यशया पुंसः सङ्गस्तेषुपजायते सङ्गात् सञ्जायते कामः कामात् क्रोधो विजायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशः बुद्धिनाशात् प्रणश्यति रागद्वेषविमुक्तैस्तु विषयानिन्द्रियैश्चरन् आत्मविषयैर्विधेयात्मा प्रसादम् अधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो ह्याशु बुद्धिप्रवतिष्ठते नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न च भावयतः शान्तिः अशान्तस्य कुतः सुखम् इन्द्रियाणां हि चरतां यन्मनोनुविधीयते तद्दस्य हरति प्रज्ञां वायुर्नावम् इवाम्भसि तस्माद्यस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता यानिशा सर्वभूतानां तस्यां जागर्ति संयमी यस्यां जागृति भूतानि सनीशा पश्यतो मुनेः आपूर्यमानामचलप्रतिष्ठां समुद्रमाप प्रवशन्ति यद्वत् तद्वात् कामयं प्रवश्यन्ति सर्वे स शान्तिमाप्नोति न कामकामी विहाय कामान् यः सर्वान् पुमां चरति निःस्पृहः निर्ममो निरहङ्कारः स शान्तिम् अधिगच्छति एषा ब्राह्मी स्थितिः पार्थ नैनां प्राप्य विमुह्यति स्थित्वा स्यामन्तकालेऽपि ब्रह्म निर्वाणमृच्छति ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे सांख्ययोगो नाम द्वितीयोऽध्यायः हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे राम राम हरे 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 राम राम हरे कृष्णा अथ तृतीयोऽध्यायः कर्मयोगः अर्जुन उवाच हरे कृष्ण unmute हरे कृष्ण हरे कृष्ण माताजी केक्कुनुंडो कैन यू हियर मी yes mataji hare krishna ओके थैंक यू हरे कृष्ण माताजी ओम नमो भगवते वासुदेवाय अथ तृतीयोऽध्यायः कर्मयोगः अर्जुन उवाच जायसि चेत् कर्मणस्ते मदा बुद्धिर्जनार्दन तत्किं कर्मणि घोरे मां नियोजयसि केशव व्यामिश्रेण वाक्येन बुद्धिं मोहयसीव मे तदेकं वद निश्चित्य येन श्रेयोऽहमाप्नुयाम् श्रीभगवानुवाच
लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनां न कर्मणामनारम्भा नैष्कर्म्यं पुरुषोऽश्नुते न च सन्न्यस्सनादेव सिद्धिं समधिगच्छति न हि कश्चित् क्षणमपि जातु तिष्ठत्य कर्मकृत् कार्यदेह्यवशः कर्म सर्वप्रकृतिजैर्गुणैः कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारस उच्यते यस्त्विन्द्रियाणि मनसा नियम्यारभतेऽर्जुन कर्मेन्द्रियै कर्मयोगः असक्तः स विशिष्यते नियतं कुरु कर्मत्वं कर्मज्यायो ह्यकर्मणः शरीरयात्रा विजते न प्रसिद्ध्येद कर्मणः यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः तदर्थं कर्म कौन्तेय मुक्तसङ्गा समाचर सह यज्ञा प्रजा सृष्ट्वा पुरोवाचा प्रजापतिः अनेन प्रसविष्यद्वा मेषवोत्तिष्ठ कामधु देवान् भावयतानेन ते देवा भावयन्तुवः परस्परं भावयन्तः श्रेयः परमवाप्स्यथा इष्टान् भोगान् हि वो देवा दास्यन्ते यज्ञभाविताः तैर्दत्तान प्रदायेभ्यो यो भुङ्क्तेस्तेन एव सः यज्ञशिष्टशिनः सन्तो मुच्यन्ते सर्वकिल्बिषैः भुङ्यते ते त्वघं पापं ये पचन्त्यात्मकारणात् अन्नाद् भवन्ति भूतानि पर्जन्यादनसम्भवः यज्ञाद् भवति पर्जन्यो यज्ञकर्मसमुद्भवः कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरसमुद्भवम् तस्मात् सर्वगतं ब्रह्मा नित्यं यज्ञे प्रतिष्ठितम् एवं प्रवर्तितं चक्रं नानुवर्तयति हयः अघायुरिन्द्रियारामो मोघं पार्थ स जीवति यस्त्वात्मारतिरेव स्यात् आत्मतृप्तश्च मानवः आत्मन्येव च सन्तुष्टा तस्य कार्यं न विद्यते नैव तस्य कृतेनार्थो न कृतेनेह कश्चन नाचास्य सर्वभूतेषु कश्चिदर्थव्यभाश्रयः तस्मादसक्तः सततं कार्यं कर्म समाचर असक्तो ह्याचरन् कर्म परमाप्नोति पूरुषः कर्मण्यैव हि संसिद्धिं मास्तिदा जनकादयः लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हसि यद्यादाचरति श्रेष्ठास्तत्तदेवोदरो जनाः स यत्प्रमाणं कुरुते लोकस्तदनुवर्तते न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन नानवाप्तमवाप्तव्यं वर्त एव च कर्मणि यदि ह्यहं न वर्तेयं जातु कर्मण्यदन्द्रितः मम वर्मानुवर्तन्ते मनुष्या पार्था सर्वशः उल्सीदेयुरिमे लोका न कुर्यां कर्म चेदहं सङ्गरस्य च कर्ता स्यामुपहन्यामि मा प्रजाः सक्ता कर्मण्य विद्वांसो यथा कुर्वन्ति भारत कुर्याद्विद्वांस्तदा शक्तिर्जिगीषुर्लोकसङ्ग्रहम् न बुद्धिभेदं जनेयत् अज्ञानं कर्म संगिनां जोषयेत् सर्वकर्माणि विद्वान् युक्तसमाचरन् प्रकृते क्रियमाणानि गुणे कर्माणि सर्वशः अहङ्कारा विमूढात्मा कर्ताहमिति मन्यते तत्त्ववित्तु महाबाहो गुणकर्म विभागयोः गुणा गुणेषु वर्तन्ते इति मत्वा न संजते प्रकृतेर्गुणसम्मूढा संजन्ते गुणकर्मसु तान् कृत्स्नविदो मन्दान् कृत्स्नविन्न विचालयेत् मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्म चेतसा निराशीर्निर्ममो भूत्वा युद्धस्य विगतज्वरः ये मे मदमिदं नित्यम् अनुतिष्ठन्ति मानवाः श्रद्धावन्तो न सूयन्तो मुच्यन्ते तेऽपि कर्मभिः ये त्वेदभ्यसूयन्तो नानुतिष्ठन्ति मे मदं सर्वज्ञानविमूढांस्तान् विद्धि नष्टान् चेतसः सदृशं चेष्टते स्वस्य प्रकृतेर्ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रहः किं करिष्यति इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषो व्यवस्थितौ
तयोर्नवशमागच्छेत् तौहस्य परिबन्धिनौ श्रेयान् स्वधर्मो विगुणा परधर्मात् स्वनिष्ठितात् स्वधर्मे निधनं श्रेया परधर्मो भयावहः। अर्जुन उवाच अध केन प्रयुक्तोऽयं पापं चरति पूरुषः अनिश्चन्नपि वार्ष्णेय बलादिव नियोजितः। श्रीभगवानुवाच काम एषा क्रोध एषा रजो गुणसमुद्भवः महाशनो महापाप्मा विद्येना इह वैरिणं धूमेन व्रियते वह्निर्यदा दर्शो मलेन च यदोद्बलेनावृतो गर्भस्तथा तेनेदनावृतम् आवृतं ज्ञानमेदेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पूरेणालनेन च इन्द्रियाणि मनोबुद्धिरस्याधिष्ठानमुच्यते एतैर्विमोहयत्येषा ज्ञानमावृत्य देहिनम् तस्मात् त्वमिन्द्रियाण्याद्यो नियम्य भरतर्षभ पाप्मानं प्रजहिह्येनं ज्ञानविज्ञाननाशनम् इन्द्रियाणि पराण्याहुरिन्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धिर्यो बुद्धे परतस्तु सः एवं बुद्धे परं बुद्धा संस्तभ्यात्मानमात्मना जहि शत्रुं महाबाहो कामरूपं दुरासदम्। इति श्रीभगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मयोगो नाम तृतीयो हरे कृष्णा प्रभु जी। ओम नमो भगवते वासुदेवाय। अथ चतुर्थोऽध्यायः ज्ञान कर्म संन्यास योगः। श्री भगवानुवाच इमं विवस्वते योगं प्रोक्तवानहमव्ययं विवस्वान्मनवे प्राह मनुरिक्ष्वाकवे ब्रवीत् एवं परम्परा प्राप्तम् इमं राजर्षयो विदुः सकाले नेह महता योगो नष्ट परं तप स एवायं मया तेद्य योग प्रोक्त पुरातनः भक्तोऽसि मे सखा चेति रहस्यं खेददुत्तमम्। अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतद्विजानीयां त्वमादौ प्रोक्तवानिति। श्रीभगवानुवाच बहूनि मे विदितानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेद परं तप अजोऽपि सन्नवेयात्मा भूतानामीश्वरो विसन् प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे जन्म कर्म च मे दिव्यम् एवं यो वेत्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन वीतरागभयक्रोधः मन्मया मामुपाश्रिताः बहवो ज्ञानतपसा बोधा मद्भावमागताः ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम् मम वर्त्मानुवर्तन्ते मनुष्या पार्थ सर्वशः काङ्क्षन्त कर्मणां सिद्धिं
यजन्त इह देवताः क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मज चातुर्वर्ण्यं महासृष्टं गुणकर्म विभागशः तस्य कर्तारमपि मां विद्य कर्तारमव्ययम् न मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा इति मां योऽभिजानाति कर्मभिर्न स बध्यते एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वै पूर्वतरं कृतं किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्ष्यसे शुभात् कर्मणो ह्यपि बोद्धव्यं च विकर्मणः अकर्मणश्च बोद्धव्यं गहना कर्मणो गतिः कर्मण्यकर्म यः पश्येत् अकर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु स युक्तः कृष्णः कर्मकृत् यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः ज्ञानाग्निदग्धकर्माणं तमाहु पण्डितं बुधाः त्यक्त्वा कर्मफलासङ्गं नित्यतृप्तो निराश्रयः कर्मण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः निराशीर्यतचित्तात्मा त्यक्त सर्वपरिग्रहः शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम् यदृच्छालाभसन्तुष्टो द्वन्द्वातीतो विमत्सरः समसिद्धावसिद्धौ च कृत्वापि न निबध्यते यदसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञायाचरतः कर्म समग्रं प्रवील्यते ब्रह्मार्पणं ब्रह्महविर्ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्म कर्म समाधिना दैवमेवापरे यज्ञं योगिनः पर्युपासते ब्रह्माज्ञावपरे यज्ञं यज्ञेनैवोपजुह्वति श्रोत्रादीनीन्द्रियाण्यन्ये संयमाग्निषु जुह्वति शब्दादीन् विषयानन्य इन्द्रियाग्निषु जुह्वति सर्वाणि इन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयमयोगाग्नौ जुह्वति ज्ञानदीपिरे द्रव्ययज्ञस्तपो यज्ञाः योगायज्ञस्तथा परे स्वाध्यायज्ञानयज्ञाच्च यतयः संशितव्रताः अपाने जुह्वति प्राणं प्राणे पानं तथा परे प्राणापानगतिरुद्ध्वा प्राणायामपरायणाः अपरे नियताहाराः प्राणान् प्राणेषु जुह्वति सर्वे वेदे यज्ञविदो यज्ञक्षपितकल्मषाः यज्ञशिष्टामृतभुजो यान्ति ब्रह्म सनातनं न्यायं लोकोऽस्त्य यज्ञस्य कुतोऽन्यकुरु सत्तमा एवं बहुविधा यज्ञाः वितता ब्रह्मणो मुखे कर्मजान् विद्धितान् सर्वान् एवं ज्ञात्वा विमोक्ष्यसे श्रेयान् द्रव्यमयात् यज्ञात् ज्ञानयज्ञपरं तप सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्ष्यन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः यज्ञात्वा न पुनर्मोहम् एवं यास्यसि पाण्डव येन भूतान्यशेषेण द्रक्ष्यस्यात्मन्यथो मयि अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्लवेनैव
वृजिनं सन्तरिष्यसि यथैथांसि समिध्योऽग्निर्हि भस्मसात् कुरुतेऽर्जुन ज्ञानाग्नि सर्वकर्माणि भस्मसात् कुरुते तथा न हि ज्ञानेन सदृशं पवित्रमिह विद्यते तत्स्वयं योगसंसिद्धः कालेनात्मनि विन्दति श्रद्धावान् लभते ज्ञानं तत्परः संयतेन्द्रियः ज्ञानं लब्ध्वा परां शान्तिम् अचिरेणाधिगच्छति अज्ञच्छा श्रद्धानच्च संशयात्मा विनश्यति न्यायं लोकोऽस्ति न परो न सुखं संशयात्मनः योगसन्न्यस्तकर्माणं ज्ञानसंच्छिन्न संशयम् आत्मबन्धं न कर्माणि निबध्नन्ति धनज्ञया तस्मादज्ञानसम्भूतं हृदस्थं ज्ञानासीनात्मनः चित्तैनं संशयं योगम् आतिष्ठोत्तिष्ठ भारत। ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां हरे कृष्ण हरे कृष्ण हरे हरे राम हरे हरे राम राम हरे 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 ओम श्री परमात्मने नमः। अथ पंचमोऽध्यायः कर्म संन्यास योगः। अर्जुन उवाच संन्यासं कर्मणां कृष्ण पुनर्योगं च शंससि यच्छ्रेय एतयोरेकं तन्मे ब्रूहि सुनिश्चितम्। श्रीभगवानुवाच कर्मयोगश्च निःश्रेयस्करावुभौ तयोस्तु कर्म संन्यासात् कर्मयोग विशिष्यते। ज्ञेयः नित्यसंन्यासी यो न त्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते। सांख्ययोगौ पृथक् बालाः प्रवदन्ति न पंडिताः एकमप्यस्थितः सम्यग् उभयोर्विन्दते फलम्। अतः यत सांख्यै प्राप्यते स्थानं तद योगैरपि गम्यते। एकं सांख्यं न योगं च यः पश्यति स पश्यति। संन्यासस्तु महाबाहो दुःखमाप्तुमयोगतः योगयुक्तो मुनिर्ब्रह्म न चिरेणाधिगच्छति। योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मभूतात्मा कुर्वन्नपि न लिप्यते। नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्ववित्। पश्यन् शृण्वन् स्पृशन् जिघ्रन् अश्नन् गच्छन् स्वपन् श्वसन् प्रलपन् विसृजन् गृह्णन् उन्मिषन् निमिषन्नपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्त इति धारयन् ब्रह्मण्याधाय कर्माणि सङ्गं त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपत्रविमाम्भसा कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वात्मशुद्धये। युक्तः कर्म फलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकीम्। अयुक्तः कामकारेण फले सक्तो निबध्यते। सर्वकर्माणि मनसा संयस्यास्ते सुखं वशी नवद्वारे पुरे देहि नैव कुर्वन्न कारयन् न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभुः।
न कर्मफल संयोगं स्वभावस्तु प्रवर्तते नादत्ते कस्यचित् पापं न चैव सुकृतं विभुः अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जन्तवः ज्ञानेन तु तत् ज्ञानं येषान्नाश्रितमात्मनः तेषामादित्यवज्ञानं प्रकाशयति तत्परं तद्बुद्धयस्तदात्मानः तन्निष्ठास्तत्परायणाः गच्छन्त्य पुनरावृत्तिं ज्ञाननिधूत कल्मषाः विद्या विनय संपन्ने ब्राह्मणे गविहस्तिनि शुनि चैव श्वपाके च पंडिताः समदर्शिनः इहैव तर्जितः संगः येषां साम्येत स्थितं मनः निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि ते स्थिताः न प्रहृष्येत् प्रियं प्राप्य नो द्विजते प्राप्य चाप्रियं स्थिरबुद्धिरसम्मूढः ब्रह्मविद् ब्रह्मणि स्थितः बाह्यस्पर्शेष्वसक्तात्मा विन्दत्यात्मनि यत्सुखं स ब्रह्मयोगयुक्तात्मा सुखमक्षयमश्नुते ये हि स्वं स्पर्शजा भोगाः दुःखयोनय एव ते आद्यन्तवन्तः कौन्तेय न तेषु रमते बुधः शक्नोति हैव यः सोढुं प्रकाशशरी विमोक्षणात् कामक्रोधोद्भवो वेगं स युक्तः स सुखी नरः योऽन्तः सुखोऽन्तरारामः तथान्तर्ज्योतिरेव यः स योगी ब्रह्मनिर्वाणं ब्रह्मभूतोऽधिगच्छति लभन्ते ब्रह्मनिर्वाणं ऋषयः क्षीणकल्मषाः छिन्नद्वैधायतात्मानः सर्वभूतहिते रताः कामक्रोधवियुक्तानां यतचेतसाम् अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनां स्पर्शान् कृत्वा बहिर्बाह्यान् चक्षुश्चैवान्तरे भ्रुवोः प्राणापानौ रसमौ कृत्वा नासाभ्यन्तरचारिणौ यतेन्द्रियमनोबुद्धिः मुनिर्मोक्षपरायणः विगतेच्छाभयक्रोधः यः सदा मुक्त एव सः भोक्तारं यज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे कर्म संन्यास योगो नाम पंचमोऽध्यायः। हरे कृष्ण हरे हरे राम हरे राम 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 हरे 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 राम हरे हरे ओम नमो भगवते वासुदेवाय। हरे कृष्णा। Hare Krishna Mataji, you are taking chapter 5, chapter 6. Chapter 6, yes, I had allotted, Mataji. Okay. Yeah. Om Namo Bhagavate Vasudevaya. Om Namo Bhagavate Vasudevaya. Om Namo Bhagavate Vasudevaya. Om Sri Paramatmane Namaha. षष्ठोऽध्यायः श्री भगवानुवाच अनाश्रितः कर्मफलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च न निरग्निर्न चाक्रियः यं संन्यासम् इति प्राहुर्योगं तं विद्धि पाण्डव न यस्यन्यस्त संकल्पः योगी भवति कश्चन आरुरुक्षोर्मुनेर्योगम् कर्म कारणमुच्यते योगारूढस्य तस्यैव समकारणमुच्यते
यदा हीनेन्द्रियार्थेषु न कर्मस्वनुसज्जते सर्वसङ्कल्पसन्न्यासी योगारूढस्तदोच्यते उद्धरेत् आत्मनात्मानं नात्मानम् अवसादयेत् आत्मैव यात्मनो बन्धुः आत्मैव रिपुरात्मनः बन्धुरात्मात्मनस्तस्य येनात्मैवात्मनः जितः अनात्मनस्तु शत्रुत्वे वर्तेतात्मैव शत्रुवत् जितात्मनः प्रसन्तस्य परमात्मा समाहितः शीतोष्णसुखदुःखेषु तथा मानापमानयोः ज्ञानविज्ञानतृप्तात्मा कुतस्थो विजितेन्द्रियः युक्त इत्युच्यते योगी समलोष्टात्मकाञ्चनः सुरन्मित्रार्युदासीन मध्यस्थ द्वेष्य बन्धुषु साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते योगी युञ्जित सततम् आत्मानं रहसि स्थितः एकाकीयत चित्तात्मा निराशीरपरिग्रहः शुचौ देशे प्रतिष्ठाप्य स्थिरम् आसनमात्मनः नात्युच्छ्रितं नातिनीचं चैलाजिनः कुशोत्तरं तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः उपाविश्यासने युञ्ज्याद् योगमात्मविशुद्धये समं कायशिरोग्रीवं धारयन् चलं स्थिरः सम्प्रेक्ष्य नासिकाग्रं स्वं दिशश्चानवलोकयन् प्रशान्तात्मा विगतभिर् ब्रह्मचारी व्रते स्थितः मनः संयम्य यमच्चित्तः युक्तासितमत्परः युञ्जनेवं सदात्मानं योगी नियतमानसः शान्तिं निर्वाणपरमं मत्संस्थामधिगच्छति नात्यस्नतस्तु योगोऽस्ति न चैकान्तम् अनस्नतः न चाति स्वप्नचिदस्य जाग्रतो युक्ताहाराविहारस्य युक्ता चेतस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः यदा विनियतं चित्तम् आत्मन्येवावतिष्ठते निःस्पृहः सर्वकर्मेभ्यः युक्त इत्युच्यते तदा यथा दीपो निवातस्थः निङ्गते सोपमा स्मृता योगिनो यत चित्तस्य युञ्जतो योगम् आत्मनः यत्रो परमते चित्तं निरुद्धं योगस्सेवया यत्र चैवात्मनात्मानं पश्यनात्मनि तुष्यति सुखम् आत्यन्तिकं यत्तद् बुद्धिग्राह्यम् अतीन्द्रियं वेत्ति यत्र न चैवायं स्थितश्चलति तत्त्वतः यं लब्ध्वा चापरं लाभं मन्यतेनाधिकं ततः यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते तं विद्या दुःखसंयोगा वियोगं योग सन्निहितं स निश्चयेन योक्तव्यः योगनिर्विण्ण चेतसा संकल्प प्रभवान् कामां त्यक्त्वा सर्वान् न शेषतः मनसेवेन्द्रिय ग्रामं विनियम्य समन्ततः शनै शनैरुपरमेत् बुद्ध्या धृतिगृहीतया आत्मसंस्थं मनः कृत्वा न किञ्चिदपि चिन्तयेत् यतो निश्चरति मनश्चञ्चलमास्थिरं ततस्ततो नियम्यैतदात्मन्येव वसंनयेत् प्रशान्तमनसं येनं योगिनं सुखमुत्तमम् उपैति शान्त रजसं ब्रह्मभूतम् अकल्मषं युञ्जनेवं सदात्मानं योगी विगतकल्मषः सुखेन ब्रह्म संस्पर्शम् अत्यन्तं सुखमश्नुते सर्वभूतस्थमात्मानं सर्वभूतानि चात्मनि इक्षते योगयुक्तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति सर्वभूतस्थितं यो मां भजत्येकत्वम् आस्थितः सर्वथा वर्तमानोऽपि योगी मयि वर्तते आत्म उपमेन्न सर्वत्र समं पश्यति यो न सुखं वा यदि वा दुःखं स योगी परमो मतः अर्जुन योऽयं योगस्त्वया प्रोक्तः सम्येन मधुसूदन एतस्याहं न पश्यास्थितं स्थिरां चञ्चलं हि मनः कृष्ण प्रमाथि बलवदृढं तस्याहं निग्रहं मन्ये वायोरिव स दुष्कुरम् श्री भगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येन च गृह्यते असंशयात्मना योगो दुष्प्राप इति मे मतिः वस्यात्मना तु यतता शक्यो वाप्तुम् उपायतः अर्जुनोवाच अयति श्रद्धयोपेतो योगाच्चल्यमानसः अप्राप्य योगसंसिद्धिं कामतिं कृष्ण गच्छति
कच्चिन्नो भयविभ्रस्तच्चिन्नाभ्रमीव नश्यति अप्रतिष्ठो महाबाहो विमूढो ब्राह्मणपथि एतन्मे संशयं कृष्ण चेत्तुम् अर्हस्य शेषतः त्वदन्य संशयस्यास्य चेता न युपपद्यते श्रीभगवानुवाच पार्थ नैवेह नामुत्र विनाशस्तस्य विद्यते न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति प्राप्य पुण्यकृतां लोकान् उषित्वा शाश्वती समाः शुचिनं श्रीमतां गेः योगभ्रष्टभिजायते अथ वा योगिनामेव कुले भवति धीमतामेतद्धि दुर्लभतरं लोके जन्म यदीदृशं तत्र तं बुद्धिसंयोगं लभते पौर्वदेहिकं यतते च ततो भूयः संसिद्धौ कुरु नन्दन पूर्वाभ्यासेन तेनैव ह्रियते यावसोऽपि सः जिज्ञासुरपि योगस्य शब्दब्रह्माति वर्तते प्रयत्नाद्यतमानस्तु योगी संशुद्ध किल्बिषः अनेक जन्म संसिद्धस्ततो याति परं गतिम् तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽपि मतोऽधिकः कर्मिभ्यश्चाधिको योगी तस्मात् योगी भवार्जिनो योगिनामपि सर्वेषां मद्गतेनान्तरात्मना श्रद्धावान् भजते यो मां समे युक्ततमो मतः ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे आत्मसंयम योगो नाम हरे कृष्णा हरे षष्ठोऽध्यायः हरे कृष्ण हरे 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 राम हरे राम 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 हरे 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 राम हरे राम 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 हरे हरे राम कृष्ण हरे हरे राम कृष्ण राम कृष्ण राम कृष्ण हरे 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 राम हरे Fatimata ji, I think after 7 also I don't see. I'll take that up. Hare Krishna माताजी ओम नमो भगवते वासुदेवाय श्री दीपा माताजी Okay, Mataji. I can't see you. Continue, Mataji. हरे कृष्ण अथ सप्तमोऽध्यायः ज्ञानविज्ञानयोगः श्रीभगवानुवाच मय्यासक्तः मनः पार्थ योगं यञ्जन्मदाश्रयः असंशयं समग्रं मां यथा ज्ञास्यसि तच्छृणु ज्ञानं तेऽहं सविज्ञानं वक्ष्याम्यस्य शेषतः यज्ञात्वा नेह भूयोऽन्यत् ज्ञातव्यमवशिष्यते मनुष्याणां सहस्रेषु कश्चिद् यतति सिद्धये यततामपि सिद्धानां कश्चिन्मां वेत्ति तत्त्वतः भूमिरापो नलो वायुः मनो बुद्धिरेव च अहङ्कार इति यं मे भिन्ना प्रकृतिरष्टदाम् अपरेयमितस्त्वन्यां प्रकृतिं विद्धि मे परां जीवभूतं महाबाहो यया एतं धार्यते जगत् येतो ध्योनीनि भूतानि सर्वन्नीतान् नित्युपधारयाम् अहं कृष्णस्य जगतः प्रभवः प्रलयस्तदा मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय मयि सर्वमिदं प्रोतं श्रोत्रे मणिगणा इव तसोऽहमप्सु कौन्तेय प्रभास्मि शशि सूर्ययोः प्रणवः सर्ववेदेषु शब्दः के पौरुषं ऋषो पुण्यो गन्धः पृथ्वीव्यां च तेजश्चास्मि विभावसो जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु बीजं मां सर्वभूतानां विद्धि पार्थ सनातनं बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहं बलं बलवतां चाहं कामरागविवर्जितां धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभा ये चैव सात्विका भावा राजसा तामश्च ये मत्त एवेति तान् विद्धि न त्वहं तेषु ते मयि त्रिभिर्गुणमयैर्भावैः येभिः सर्वमिदं जगत् मोहितं नाभिजानाति मामेभ्यः परमव्ययम् दैवी ह्येषा गुणमयी मम माया दुरत्यया मामेव ये प्रपद्यन्ते मायामेतां तरन्ति ते न मां दुष्कृतिनो मूढाः प्रपद्यन्ते नराधमाः मायया प्रहृतज्ञानाः सुरं भावमाश्रितः चतुर्विधा भजन्ते मां जनाः सुकृतिनोऽर्जुन
आर्तो जिज्ञासुरर्तार्ति ज्ञानी च भरतर्षभा तेषां ज्ञाने नित्ययुक्ता एकभक्तिर्विशिष्यते प्रियो हि ज्ञानिनोत्यर्थम् अहं स च मम प्रियः उदारः सर्व एवैते ज्ञानी त्वामैव मे मतम् आश्रितः स हि युक्तात्मा मामेवानुत्तमां गतिम् बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति समहात्मा सुदुर्लभः कामैस्तैर्हृतज्ञानाः प्रपद्यन्तेऽन्यदेवताः तं तं नियममास्थाय प्रकृत्या नियताः स्वया यो यो यां यां तनुं भक्तः श्रद्धयार्चितुमिच्छति तस्य तस्याचलं श्रद्धां तामेव विददाम्यहं सतया श्रद्धया युक्तः तस्याराधनसमीहते लभते च ततः कामान् मयैव विहितान् हितान् अन्तवन्तु फलं तेषां तद्भवत्यल्पमेधसां देवान् देवयजो यान्ति मद्भक्ता यान्ति मामपि अव्यक्तं व्यक्तिमापन्नं मन्यन्ते माम बुद्धयः परं भावमजानन्तो माम व्ययमनुत्तमं नाहं प्रकाशः सर्वस्य योगमाया समावृतः मूढोऽयं नाभिजानाति लोको मामजमव्ययम् वेदाहं समतीतानि वर्तमानानि च अर्जुन भविष्यानि च भूतानि मां तु वेद न कश्चन इच्छाद्वेषसमुत्तेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप येषां द्वन्द्वगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ता भजन्ते मां दृढव्रताः जरामरणमोक्षाय मामाश्रित्य यतन्ति ये ते ब्रह्म तद्विदुः कृष्णम् अध्यात्मं चर्म चाखिलं साधिभूतादिदैवं मां साधियज्ञं च ये विदुः प्रयाणकालेऽपि च मां तो ये विदुर्युक्तचेतसः ॐ तत्सदिति श्रीमद्भगवद्गीता उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानविज्ञानयोगो नाम सप्तमोऽध्यायः हरे कृष्णा हरे कृष्णा कृष्ण कृष्ण हरे कृष्ण हरे कृष्ण हरे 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 राम राम हरे राम हरे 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 राम हरे राम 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 हरे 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 राम राम हरे हरे राम राम हरे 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 राम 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 Hare Krishna. Hare Krishna. Am I audible? Yes, Mataji, Sudha Mataji, start your video, Mataji. Hare Krishna. Am I audible? Yes, you're audible. Can you start your video, Mataji? Yeah. Video is not working properly. Hare Krishna. You can start, Mataji. Om Shri Paramatmane Namaha. Shrimad Bhagavad Gita. Atha Akshara Brahma Yogo Nama. Ashthamodhyayah. Arjuna Uvacha. किं तद्ब्रह्म किमध्यात्मं किं कर्म पुरुषोत्तम अधिभूतं च किं प्रोक्तम् अधिदैवं किमुच्यते अधियज्ञः कथं कोत्र देहेऽस्मिन् मधुसूदन प्रयाणकाले च कथं ज्ञेयोऽसि नियतात्मभिः अक्षरम् श्रीभगवानुवाच अक्षरं ब्रह्म परमं स्वभावोऽध्यात्ममुच्यते भूतभावोद्भवकरो विसर्गकर्म संहितः अधिभूतं क्षरो भाव पुरुषस्यादिदैवतम् अधियज्ञोऽहमेवात्र देहे देहभृतां वर अन्तकाले च मामेव स्मरन् मुक्त्वा कलेवरम् यः प्रयाति समद्भावं याति नास्त्यत्र संशयः यं यं वापि स्मरन् भावन् त्यजत्यन्ते कलेवरम्
तन्तमेवैति कौन्तेय सदा तद्भावभावितः तस्मात् सर्वेषु कालेषु मामनुस्मरयुध्य च मय्यर्पितमनो बुद्धिर्मामे वैश्यस्य संशयम् अभ्यासयोगयुक्तेन चेतसा नान्यगामिना परमं पुरुषं दिव्यं याति पार्थानुचिन्तयन् कविं पुराणमनुशासितारम् अणोरणीयान् समनुस्मरेद्यः सर्वस्य धातारमचिन्त्य रूपम् आदित्यवर्णं तमसः परस्तात् प्रयाणकाले मनसाचलेन भक्त्या युक्तो योगबलेन चैव भ्रुवोर्मध्ये प्राणमावेश्य सम्यक् ततं परं पुरुषमुपैति दिव्यम् यदक्षरं वेदविदो वदन्ति विशन्ति यद्यतयो वीतरागाः यदिच्छन्तो ब्रह्मचर्ये चरन्ति तत्ते पदं संग्रहेण प्रवक्ष्ये सर्वद्वाराणि संयम्य मनोहृदि निरुध्य च मूर्ध्याधायात्मनः प्राणम् आस्थितो योगधारणाम् ओमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् यः प्रयाति त्यजन् देहं स याति परमां गतिम् अनन्यचेतसा सततं यो मां स्मरति नित्यशः तस्याहं सुलभः पाथ नित्ययुक्तस्य योगिनः मामुपेत्य पुनर्जन्म दुःखालयमशाश्वतम् नाप्नुवन्ति महात्मानः संसिद्धिं परमां गताः आब्रह्मभुवनाल्लोकाः पुनरावर्तिनोऽर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते सहस्रयुगपर्यन्तम् अहर्यब्रह्मणो विदुः रात्रिं युगसहस्रान्तान् देहोरात्रविदो जनाः अव्यक्ताद्व्यक्तयः सर्वाः प्रभवन्त्यहरागमे रात्र्यागमे प्रलीयन्ते तत्रैवाव्यक्तसंज्ञके भूतग्रामसैवायं भूत्वा भूत्वा प्रलीयते रात्र्यागमे वशः पाथ प्रभवत्यहरागमे परस्तस्मात् भावोऽन्यो व्यक्तो व्यक्तात् सनातनः यस्य सर्वेषु भूतेषु नश्यत्सु न विनश्यति अव्यक्तोऽक्षरम् इत्युक्तः समाहुः परमां गतिम् यं प्राप्य न निवर्तन्ते तद्धाम परमं मम पुरुषस्य परः पाथ भक्त्या लभ्यस्वनन्यया यस्यान्तस्थानि भूतानि येन सर्वमिदं ततं यत्र काले त्वनावृत्तिम् आवृत्तिं चैव योगिनः प्रयाता यान्ति तं कालं वक्ष्यामि भरतर्षभ अग्निर्ज्योतिरः शुक्लः षण्मासा उत्तरायणम् तत्र प्रयाता गच्छन्ति ब्रह्मविदो जनाः धूमो रात्रिस्तथा कृष्णः षण्मासा दक्षिणायनम्
तत्र चान्द्रमसै ज्योतिर्योगी प्राप्य निवर्तते शुक्लकृष्णे गतिहेते जगतश्वासते मते एकया यात्यनावृत्तिम् अन्याया वर्तते पुनः नैति नैते स्मृति पार्थ जानन् योगी मोह्यति कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन वेदेषु यज्ञेषु तपस्सु चैव दानेषु यत् पुण्यफलं प्रतिष्ठम् अत्येति तत्सर्वमिदं विदित्वा योगी परं स्थानमुपैति चाद्यम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे अक्षरब्रह्मयोगो नाम अष्टमोऽध्यायः। कृष्ण हरे कृष्ण हरे कृष्ण हरे हरे कृष्ण हरे कृष्ण कृष्ण हरे हरे राम हरे राम हरे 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 राम राम हरे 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 कृष्ण। ओम नमो भगवते वासुदेवाय। ओम श्री परमात्मने नमः। अथ नवमोऽध्यायः। श्री भगवानुवाच इदं तु ते गुह्यतमं प्रवक्ष्याम्यनसूयवे ज्ञानं विज्ञानसहितं यज्ञात्वा मोक्ष्यसे शुभात्। राजविद्या राजगुह्यं पवित्रमिदमुत्तमम् प्रत्यक्षावगमं धर्म्यं सुसुखं कर्तुमव्ययम्। अश्रद्धानाः पुरुषा धर्मस्यास्य परन्तप अप्राप्यमान् निवर्तन्ते मृत्युसंसारवर्त्मनि। मया ततमिदं सर्वं जगदव्यक्तमूर्तिना मत्स्थानि सर्वभूतानि न चाहन्ते स्वस्थितः न च मत्स्थानि भूतानि पश्य मे योगमैश्वरम्। भूतभृन्न च भूतस्थो ममात्मा भूतभावनः यथाकाशस्थितो नित्यं वायुः सर्वत्र गो महान् तथा सर्वाणि भूतानि मत्स्थानीत्युपधारय। सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकाम् कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहम्। प्रकृतिं स्वामवष्टभ्य विसृजामि पुनः पुनः। भूतग्राममिमं कृत्स्नम् अवशं प्रकृतेर्वशात् न च मान्तानि कर्माणि निबद्धन्ति धनञ्जय। उदासीनवदासीनम् असक्तन्तेषु कर्मसु मयाध्यक्षेण प्रकृतिः सूयते सचराचरम्। हेतुनानेन कौन्तेय जगदद्विपरिवर्तते अवजानन्ति मां मूढा मानुषीं तनुमाश्रितम् परं भावमजानन्तो मम भूतमहेश्वरम्। मोघाशामोघकर्माणो मोघज्ञानाविचेतसः राक्षसीमासुरीं चैव प्रकृतिं मोहिनीं श्रिताः। महात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रिताः भजन्त्यनन्यमनसो ज्ञात्वा भूतादिमव्ययम्। सततं कीर्तयन्तो मां यतन्तश्च दृढव्रताः नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते।
ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखम् अहं क्रतुरहं यज्ञः स्वदाहमहमौषधम् मन्त्रोऽहमहमेवाज्यम् अहमग्निरहं हुतम् पिताहमस्य जगतो माता दाता पितामहः वेद्यं पवित्रमोङ्कार ऋक्सामयजुरेव च गतिभर्ता प्रभुः साक्षी निवासः शरणं सुहृत् प्रभवः प्रलयस्थानं निधानं बीजमव्ययम् तपाम्यहमौ वर्षन् निगृह्णामृत्सृजामि च अमृतं चैव मृत्युश्च सदसच्चाहमर्जुन त्रैविद्या मां सोमपापूतपापा यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देव भोगान् ते तं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्ये मर्त्यलोकं विशन्ति एवं त्रैधर्ममनुप्रपन्ना गतागतं कामकामा लभन्ते अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् ये पुण्यदेवता भक्ता यजन्ते श्रद्धयान्विताः तेऽपि मामेव कौन्तेय यजन्त्य विधिपूर्वकम् अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु मामभिजानन्ति तत्त्वेन तस्यवन्ति ते यान्ति देवव्रता देवान् पितॄन्यान्ति पितृव्रताः भूतानि यान्ति भूतेज्या यान्ति मद्याजिनोऽपि माम् पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्त्युपहृतम् अश्नामि प्रयतात्मनः यत्करोषि यदश्नासि यज्जुहोषि ददासि यत्तपस्यसि कौन्तेय तत्कुरुस्व मदर्पणम् शुभाशुभफलैरेवं मोक्ष्यसे कर्मबन्धनैः सन्न्यासयोगयुक्तात्मा विमुक्तौ मामुपैस्यसि समोऽहं सर्वभूतेषु न मे द्वेष्योऽस्ति न प्रियः ये भजन्ति तु मां भक्त्या मयि ते तेषु चाप्यहम् अपि चेत् सुदुराचारो भजते मामनन्यभाक् साधुरेव समन्तव्यः सम्यक् व्यवसितो हि सः क्षिप्रं भवति धर्मात्मा सस्वच्छान्ति निगच्छति कौन्तेय प्रतिजानीहि न मे भक्तः प्रणश्यति मां हि पार्थिवपाश्रित्य येऽपि स्युः पापयोनयः स्त्रियो वेश्यास्तथा शूद्रास्तेऽपि यान्ति परां गतिम् किं पुनर्ब्रह्मणा पुण्या भक्ता राजर्षयस्तथा अनित्यं सुखं लोकम् इमं प्राप्य भजस्व माम् मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामे वैस्यसि युक्त्वैवम् आत्मानं मत्परायणः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे राजविद्या राजगुह्ययोगो नाम नवमोऽध्यायः। ॐ श्री हरे कृष्ण कृष्ण हरे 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 राम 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 हरे हरे कृष्ण हरे कृष्ण हरे हरे राम राम राम
भूय ए श्री भगवान वाचा भूय एव महाबाहो शृणु मे परमं वजाहा यत्तेकं प्रीयमाणाय वक्ष्यामि हितकाम्यया न मे विदुसुरगणाः प्रभवं न मकर्षयाः अकमादिर्हि देवानां मकर्षीणां च सर्वशः यो मामजमनादिं च वेत्ति लोकमहेश्वरम् असम्मूढसमर्थ्येषु सर्वपापै प्रमुच्यते बुद्धिर्ज्ञानमसम्मोहका क्षमा सत्यं दमा शमका सुखं दुःखं पवो भावो भयं चापयमेव च अहिंसा समदा तुष्टि तपोदानं यशो यशका भवन्ति भावा भूतानां मत्त एव पृथग्विदाः मकर्षया सप्त पूर्वे चत्वारो मनवस्तदा मल्पावा मानसा जाता येषां लोक इम प्रजाः एतां विभूतिं योगं च मम यो वेत्ति तत्त्वतः सो विगम्बेन योगेन युज्यते नात्र संशयः अहं सर्वस्य प्रभवो मत्त सर्वं प्रवर्तते इति मत्वा भजन्ते मां उता भावसमन्विताः मच्चित्ता मल्गतप्राणा बोधयन्ता परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयान्ति ते तेषामेवानुकम्पार्थम् अहम् अज्ञानजं तमका नाशयाम्यात्मभावस्थो ज्ञानदीपेन भास्वताम् अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यम् आदिदेवमजं विभुम् आहुस्त्वां ऋषया सर्वे देवर्षिर्नारदस्तदा असितो देवलो व्यासः स्वयं चैवा प्रविशि मे सर्वमेतद्धृतं मन्ये यन्मां वदसि केशव नचिते भगवन् व्यक्तिं विदुर्देवा न दानवाः स्वयमेवात्मनात्मानं वेदत्वं पुरुषोत्तमा भूतभावन भूदेश देवदेव जगल्पदे वक्तुमर्कस्य शेषेण दिव्याख्यात्मविभूतयाः याभिर्विभूतिभिर्लोका इमां त्वं वाप्य तिष्ठसि कथं विद्यामकं योगिन् त्वां सदा परिचिन्तयन् केषु केषु भावेषु चिन्त्योऽसि भगवन्मया विस्तरेणात्मनो योगं विभूतिं च जनार्दन भूया कथय तृप्तिर्हि शृण्वतो नास्ति मे मृदम् श्री भगवान् उवाच अन्तते कथयिष्यामि दिव्याख्यात्मविभूतयाः प्राधान्यता कुरु श्रेष्ठ नास्त्यन्तो विस्तरस्य मे अकमात्मा गुडाकेश सर्वभूताशयस्थिताः अकमादिश्च मध्यं च भूतानामन्त एव च आदित्यानामकं विष्णु ज्योतिषां रविरं सुमान् मरीचिर्मरुतामस्मि नक्षत्राणामकं शशि वेदानां सामवेदोऽस्मि देवानामस्मि वासवाः इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतनाम् रुद्राणां शङ्करश्चास्मि नित्येशो यक्षरक्षसां वसूनां पावकश्चास्मि मेरुशिखरिणामकं पुरोदसां च मुख्यं मां विधिपार्था बृहस्पतिं सेनानीनामहं स्कन्दः सरसामस्मि सागराः महर्षीणां भृगुरहं गिरामस्म्येकमक्षरं यज्ञानां व्यपजज्ञोऽस्मि स्थावराणां हिमालयाः अश्वत्था सर्ववृक्षाणां देवर्षीणां च नारदाः गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः उच्चैषवसमाश्वानां विधि माममृतोद्भवम् ऐरावतं गजेन्द्राणां नराणां च नराधिपम् आयुधानामहं वज्रं धेनूनामस्मि कामधु प्रजनश्चास्मि कन्दर्पका सर्पाणामस्मि वासुकीः अनन्तश्चास्मि नागानां वरुणो यादसामकं पितॄणामर्यमा चास्मि यमा संयमदामकं प्रह्लादश्चास्मि दैत्यानां कालाकलयदामकं मृगाणां च मृगेन्द्रोकं
वैनतेयश्च पक्षिणां पवनापवतामस्मि रामाशस्त्रभृतामकं यशाणां मकरश्चास्मि स्रोतसामस्मि जाह्नवी स्वर्गाणामादिरन्तश्च मध्यं चैवाकमर्जुन अध्यात्मविद्या विद्यानां पादा प्रवददामकम् अक्षराणामकारोऽस्मि दन्तासामासिकस्य च अहमेवाक्षया कालो दाताकं विश्वतो मुखाः मृत्यु सर्वकरश्चाकम् उद्भवश्च भविष्यतां कीर्ति श्रीवाक्च नारीणां मृदुर्मेधा धृति क्षमा बृहल्सामा तथा साम्यां गायत्री छन्दसामकं मासानां मार्गशीर्षोकं ऋतूनां कुसुमाकराः द्यूतं चलयतामस्मि तेजस्तेजस्विनामकं जयोऽस्मि व्यवसायोऽस्मि सत्त्वं सत्त्ववदामकं कृष्णीनां वासुदेवोऽस्मि पाण्डवानां धनञ्जयाः मुनीनामप्यकं व्यासका कवीनामुशना कविः दण्डो दमयतामस्मि नीतिरस्मि जिगीषदां मौनं चैवास्मि गुह्यानां ज्ञानं ज्ञानवदामकं यच्चापि सर्वभूतानां बीजं तदकमर्जुन न तदस्ति विना यस्य मया भूतं चराचरं नान्दोऽस्ति मम दिव्यानां विभूतीनां परन्तप एषा तु देशदा प्रोक्तो विभूतिर्विस्तरो मया यद्यद्विभूतिमत्सत्त्वं श्रीमद्दुर्जितमेव वा तत्तदेवावगच्छत्वं मम तेजोंशसम्भवम् अथवा बहुनैदेन किं ज्ञातेन तवार्जुन विशिष्टभ्याकमिदं कृष्णम् एकांशेनास्तितो जगल् ओम तत्सल इति श्रीमद्भगवद्गीता उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे विभूति विस्तर योगो नाम दशमोऽध्यायः। हरे कृष्ण हरे कृष्ण हरे कृष्ण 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 हरे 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 राम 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 हरे हरे राम राम हरे हरे राम राम हरे हरे राम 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 हरे हरे। Mataji, unmute yourself. Hare Krishna. हरे कृष्ण। ओम श्री कृष्ण परब्रह्मणे नमः। श्रीमद्भगवद्गीता एकादशोऽध्यायः विश्वरूप संदर्शन योगः। अर्जुन उवाच मदनुग्रहाय परमं गुह्यमध्यात्म संज्ञितं यत्त्वयोक्तं वचस्तेन मोहोऽयं विगतो मम भवाप्ययौ हि भूतानां श्रुतौ विस्तरसो मया त्वत्तः कमलपत्राक्ष माहात्म्यमपि चाव्ययम् एवमेतद्यथात्वम् आत्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपम् ऐश्वरं पुरुषोत्तम मन्यसे यदि तच्छक्यं मया द्रष्टुमिति प्रभो योगेश्वर ततो मे त्वं दर्शयात्मानमव्ययम्। श्रीभगवानुवाच पश्य मे पार्थरूपाणि शतशोधसहस्रशः नानाविधानि दिव्यानि नानावर्णाकृतीनि च पश्यादित्यान् वसून् रुद्रान् अश्विनौ मरुतस्तथा बहून्यदृष्टपूर्वाणि पश्चाश्चर्याणि भारत इहैकस्थं जगत्कृत्स्नं पश्चाद्य सचराचरं मम देहे गुडाकेश यच्चान्यद्द्रष्टुमिच्छसि न तु मां शक्यसे द्रष्टुम् अनेनैव स्वचक्षुषा दिव्यं ददामि ते चक्षुः पश्य मे योगमैश्वरम्। संजय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम् अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणम् दिव्यानेकोजटायुधम् दिव्यमाल्याम्बरधरम् दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयं देवम् अनन्तं विश्वतोमुखम् दिवि सूर्यसहस्रस्य भवेद्युगपदुत्थिता यदि भासदृशी सा स्यात् भासस्तस्य महात्मनः तत्रैकस्थं जगत्कृत्स्नं
प्रविभक्तमनेकधा अपश्यद्देवदेवस्य शरीरे पाण्डवस्तथा ततः स विस्मयाविष्टो हृष्टरोमा धनञ्जयः प्रणम्य शिरसा देवं कृताञ्जलिरभाषत। अर्जुन उवाच पश्यामि देवांस्तव देवदेहे सर्वां तथा भूतविशेषसङ्घान् ब्रह्माणमीशं कमलासनस्थं ऋषिं च सर्वानुरगां च दिव्यान् अनेकबाहूदरवक्त्रनेत्रं पश्यामि त्वां सर्वतोऽनन्तरूपं नान्तं न मध्यं न पुनस्तवादिं पश्यामि विश्वेश्वर विश्वरूप किरीटिनं गदिनं चक्रिणं च तेजोराशिं सर्वतो दीप्तिमन्तं पश्यामि त्वां दुर्निरीक्ष्यं समन्तात् दीप्तानलार्कद्युतिमप्रमेयं त्वमक्षरं परमं वेदितव्यं त्वमस्य विश्वस्य परन्निधानं त्वमव्ययः शाश्वत धर्मगोप्ता सनातनस्त्वं पुरुषो मतो मे अनादिमध्यान्तमनन्तवीर्यम् अनादिमध्यान्तमनन्तवीर्यम् अनेकबाहुं सूर्यनेत्रं पश्यामि त्वां दीप्तहुतस्य स्वतेजसा विश्वमिदं तपन्तं द्यावापरिदमन्तरं हि व्याप्तमुग्रन्थवेदं लोकत्रयं प्रव्यथितं महात्मन् अमीहि त्वां सुरसङ्घा विसन्ति केचित् भीताः प्राञ्जलयो गृह्णन्ति स्वस्ति चुक्त्वा महर्षि सिद्धसङ्घाः स्तुवन्ति त्वां स्तुतिभिः पुष्कलाभिः रुद्रादित्या वसवो ये च साध्याः विश्वेश्विनौ मरुतश्चोष्मपाश्च गन्धर्वयक्षासुरसिद्धसङ्घाः वीक्षन्ते त्वां विस्मिताश्चैव सर्वे रूपं महत्ते बहुवक्त्रनेत्रं महाबाहो बहुबाहुरुपादं बहूदरं बहुदंष्टाकरालं दृष्ट्वा लोकाः प्रव्यथिता तदाहं नभस्पृशं दीप्तमनेकवर्णं व्याप्ताननं दीप्तविशालनेत्रं दृष्ट्वा हि त्वां प्रव्यथितान्तरात्मा धृतिर्न विन्दामि समं च विष्णो दंष्टाकरालानि च ते मुखानि दृष्ट्वैव कालानलसन्निभानि दिशो न जाने न लभे च शर्मा प्रसीद देवेश जगन्निवास अमी च त्वां धृतराष्ट्रस्य पुत्राः सर्वे सहैवावनिपालसङ्घैः भीष्मो द्रोणः सूतपुत्रस्तथासो सहास्मदीयैरपि योधमुख्यैः वक्त्राणि ते त्वरमाणा विसन्ति दंष्टकराळानि भयानकानि केचिद्विलग्ना दशनान्तरेषु सन्दृश्यन्ते चूर्णितैरुत्तमाङ्गैः यथा नदीनां बहवोऽम्बुवेगाः समुद्रमेवाभिमुखा द्रवन्ति तथा तवामि नरलोकवीराः विसन्ति वक्त्राण्यभिविज्वलन्ति यथा प्रदीप्तं ज्वलनं पतङ्गाः विसन्ति नासाय समृद्धवेगाः तथैव नासाय विसन्ति लोकाः तवापि वक्त्राणि समृद्धवेगाः लेलिह्यसे ग्रसमानः समन्तात् लोकान् समग्रान् वदनैर्ज्वलद्भिः तेजोभिरापूर्य जगत् समग्रं भासस्तवोग्राः प्रतपन्ति विष्णु आख्याहि मे को भवानुग्ररूपो नमोऽस्तु ते देववर प्रसीद विज्ञातुमिच्छामि भवन्तमाज्यं न हि प्रजानामि तव प्रवृत्तिं श्रीभगवानुवाच कालोऽस्मि लोकक्षयकृत् प्रवृद्धो लोकान् समाहर्तुमिह प्रवृत्तः ऋतेऽपि त्वान्न भविष्यन्ति सर्वे एव स्थिताः प्रत्यनीकेषु योधाः तस्मात् त्वमुत्तिष्ठ यशो लभस्व जित्वा शत्रून् भुङ्क्ष्व राज्यं समृद्धं मयैवैते निहताः पूर्वमेव निमित्तमात्रं भव सव्यसाचिन् द्रोणं च भीष्मं च जयद्रथं च तन्नन्तधान्यानपि योधवीरान् मया हतां स्वं जहिमा व्यधिष्ठ युध्यस्व जेतासि रणे सपत्नां संजय उवाच एतच्छ्रुत्वा वचनं केशवस्य कृताञ्जलिर्वेपमानः किरीटी नमस्कृत्वा भूय एवाह कृष्णं सगद्गदं भीत प्रणम्य अर्जुन उवाच स्थाने ऋषिकेश तव प्रकीर्त्य जगत् प्रहृष्यत्यनुरज्यते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्घाः
कस्माच्छते ननमेरन्महात्मन् गरीयसे ब्रह्मणोऽप्यादिकत्रे अनंत देवेश जगन्निवास त्वमक्षरं सदसत्तत्परं यत् त्वमादिदेवः पुरुषः पुराणः त्वमस्य विश्वस्य परन्निधानं वेत्तासि वेद्यं च परं च धाम त्वया ततं विश्वमनन्तरूप वायुर्यमोऽग्निर्वरुणस्य शङ्खः प्रजापतिस्त्वं प्रपितामहश्च नमो नमस्ते तु सहस्रकृत्वः पुनश्च भूयोऽपि नमो नमस्ते नमः पुरस्तादध पृष्ठतस्ते नमोऽस्तु ते सर्वत एव सर्व अनंत वीर्यामित विक्रमस्त्वं सर्वं समाप्नोषि ततोऽसि सर्वः सख्यते मत्वा प्रसभं यदुक्तं हे कृष्ण हे यादव हे सख्येति अजानता महिमानं तवेदं मया प्रमादात् प्रणयेन वापि यच्चापहासाद्धमसत्कृतोऽसि विहार शय्यासन भोजनेषु एकोऽधवाप्यच्युत तत्समक्षं तक्षामये त्वामहमप्रमेयं पितासि लोकस्य चराचरस्य त्वमस्य पूज्यस्य गुरुर्गरीयां न त्वस्य मोच्यभ्यधिकः कुतोऽन्यो लोकत्रयेऽप्यप्रतिमप्रभाव तस्मात् प्रणम्य प्रणिधाय कायं प्रसादये त्वामहमी समीड्यं पितेव पुत्रस्य सख्येव सख्योः प्रियः प्रियायार्हति देव सोढुम् अदृष्टपूर्वं हृषितोऽस्मि दृष्ट्वा भयेन च प्रव्यथितं मनो मे तदेव मे दर्शय देवरूपं प्रसीद देवेश जगन्निवास किरीटिनं गदिनं चक्रहस्तम् इच्छामि त्वां द्रष्टुमहन्तदैव तेनैव रूपेण चतुर्भुजेन सहस्रबाहो भव विश्वमूर्ते श्रीभगवानुवाच मया प्रसन्नेन तव अर्जुनेदं रूपं परं दर्शितमात्मयोगात् तेजोमयं विश्वमनन्तमाज्यं यन्मे त्वदन्येन न दृष्टपूर्वं न वेदयज्ञाध्ययनैः न दानैः न च क्रियाभिर्न तपोभिरुग्रैः एवं रूपस्य च अहं नृलोके द्रष्टुं त्वदन्येन कुरु प्रवीर मा ते व्यधा मा च विमूढ भावो दृष्ट्वा रूपं घोरमिदं व्यपेतभिः प्रीतमनाः पुनस्त्वं तदेव मे रूपमिदं प्रपद्य संजय उवाच इत्यर्जुनं वासुदेवस्तथोक्त्वा स्वकं रूपं दर्शयामास भूयः आश्वासयामास च भीतमेनं भूत्वा पुनः सौम्य वपुर्महात्मा अर्जुन उवाच दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन इदानीमस्मि संवृत्तः सचेतः प्रकृतिं गतः श्रीभगवानुवाच सुदुर्दर्शमिदं रूपं दृष्टवानसि यन्मम देवा अप्यस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः नाहं वेदैर्न तपसा न दानेन न चेद्यया शक्य एवं विधो द्रष्टुं दृष्टवानसि मां यथा भक्त्या त्वनन्यया शक्यः अहमेवं विधोऽर्जुन ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परन्तप मत्कर्म कृन्मत्परमो मद्भक्तः सङ्गवर्जितः निर्वैरः सर्वभूतेषु यत्समामेति पाण्डव इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे विश्वरूप संदर्शन योगो नाम एकादशोऽध्यायः। हरिः ओम्। हरे कृष्ण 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 हरे कृष्ण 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 हरे हरे राम राम हरे राम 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 हरे राम हरे राम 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 हरे हरे राम राम हरे राम। हरे कृष्ण माता जी। हरे कृष्ण। कृष्ण प्रभु जी। ओम श्री परमात्मने नमः। अथ द्वादशोऽध्यायः भक्तियोगः। अर्जुन उवाच एवं सततयुक्ता ये भक्तास्त्वां पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमाः। श्रीभगवानुवाच मय्यावेश्य मनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेतास् ते मे युक्ततमा मताः। ये तत्क्षरमनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं च
कूटस्थमचलं ध्रुवम् सन्नियम्येन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखम् देहवद्भिरवाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धर्ता मृत्युसंसारसागरात् भवामि न चिरात् पार्थ मय्यावेशितचेतसाम् मय्येव मन आधत्स्व मयि बुद्धिं निवेशय निमथिष्यसि मय्येव अत ऊर्ध्वं न संशयः अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अतैतदप्यशक्तोऽसि कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागं ततः कुर्यात्मवान् श्रेयो हि ज्ञानमभ्यासात् ज्ञानात् ध्यानो विशिष्यते ध्यानात् कर्मफलत्यागश्चान्तिरनन्तरम् अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समदुःखः सुखक्षमी सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः मयि अर्पितमनो बुद्धिर्यो मद्भक्तः स मे प्रियः यस्मान्नो द्विजते लोको लोकान्नो द्विजते च यः हर्षामर्षभयोद्वेगे मुक्तो यः स च मे प्रियः अनपेक्षः शुचिर्दक्ष उदासीनो गतव्यतः सर्वारम्भपरित्यागी यो मद्भक्तः स मे प्रियः यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभपरित्यागी भक्तिमान्यः स मे प्रियः समशत्रौ च मित्रे च तथा मानापमानयोः शीतोष्णसुखदुःखेषु समः सङ्गविवर्जितः तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेतस्थिरमतिर्भक्तिमान् मे प्रियो नरः एतद्धर्म्यामृतमिदं यथोक्तं पर्युपासते श्रद्दधाना मत्परमा भक्तास्तेतीव मे प्रियाः ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे भक्तियोगो नाम द्वादशोऽध्यायः। हरे राम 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 हरे कृष्ण हरे कृष्ण राम कृष्ण कृष्ण हरे कृष्ण राम हरे राम हरे राम हरे राम राम हरे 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 कृष्ण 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 हरे राम हरे राम हरे हरे राम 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 हरे राम हरे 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 कृष्ण हरे राम हरे राम हरे कृष्ण। ओम नमो भगवते वासुदेवाय। ओम श्री परमात्मने नमः। अथ त्रयोदशोऽध्यायः क्षेत्र क्षेत्रज्ञ विभाग योगः। अर्जुन उवाच प्रकृतिं पुरुषं चैव क्षेत्रं क्षेत्रज्ञमेव च एतत् वेदितुमिच्छामि ज्ञानं ज्ञेयं च केशव। श्री भगवान् उवाच इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते एतद्यो वेत्ति तं प्राहुः क्षेत्रज्ञ इति तद्विदः। क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारत। क्षेत्र क्षेत्रज्ञयो ज्ञानं यत्तज्ज्ञानं मतं मम तत्क्षेत्रं यश्च यादृक्श्च यद्विकारी यतश्च यत् स च यो यत्प्रभावश्च तत्समासेन मे शृणु। ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिः विनिश्चितैः। महाभूतान्यहङ्कारो बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकञ्च पञ्चचेन्द्रियगोचराः इच्छाद्वेष सुखं दुःखं सङ्गातश्चेतना धृतिः एतत् क्षेत्रं समासेन सविकारमुदाहृतम्। अमानित्वमदम्भित्वम् अहिंसा क्षान्तिरार्जवम् आचार्योपासनं शौचं स्थैर्यमात्मविनिग्रहः इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च जन्म मृत्युजरा व्याधि दुःख दोषानुदर्शनम्। असक्तिरनभिस्वङ्गः पुत्रधारगृहादिषु नित्यं च समचित्तत्वम् इष्टानिष्टोपपत्तिषु मयि चानन्ययोगेन
भक्तिरव्यभिचारिणी विविक्तदेशसेवित्वं हरतिर्जन संसदि अध्यात्मज्ञाननित्यत्वं तत्त्वज्ञानार्थदर्शनम् एतत् ज्ञानमिति प्रोक्तम् अज्ञानं यततोऽन्यथाम् ज्ञेयं यत्तत् प्रवक्ष्यामि यज्ञात्वामृतमश्नुते अनादिमत् परमं ब्रह्म न सत्तन्नासदुच्यते सर्वतः पाणिपादं तत् सर्वतोक्षिशिरोमुखम् सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् असक्तं सर्वभृश्चैव निर्गुणं गुणभोक्तृ च बहिरन्तस्य भूतानाम् अचरं चरमेव च सूक्ष्मत्वात् तदविज्ञेयं दूरस्थं चान्तिके च तत् अविभक्तं च भूतेषु विभक्तमिव च स्थितं भूतभर्तृ च तज्ज्ञेयं ग्रसिष्णु प्रभविष्णु च ज्योतिषामपि सज्ज्योतिः तमसः परमुच्यते ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विष्ठितम् इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः मद्भक्तये तद्विज्ञाय मद्भावायोपपद्यते प्रकृतिं पुरुषं चैव विद्यनादेवोभावपि विकारांश्च गुणांश्चैव विद्धि प्रकृतिसम्भवान् कार्यकरणकर्तृत्वे हेतु प्रकृतिरुच्यते पुरुषः सुखदुःखानां भोक्तृत्वे हेतुरुच्यते पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान् कारणं गुणसङ्गोऽस्य सदसद्योनिजन्मसु उपद्रष्टानुमन्ता च भर्ता भोक्ता महेश्वरः परमात्मेति चाप्युक्तो देहेऽस्मिन् पुरुषः परः य एवं वेत्ति पुरुषं प्रकृतिं च गुणैः सह सर्वथा वर्तमानोऽपि न स भूयोऽभिजायते ध्यानेनात्मनि पश्यन्ति केचिदात्मनमात्मना अन्ये सांख्येन योगेन कर्मयोगेन चापरे अन्ये त्वेवमजानन्तः श्रुत्वान्येभ्य उपासते तेऽपि चातितरन्त्येव मृत्युं श्रुतिपरायणाः यावत् सञ्जायते किञ्चित् सत्त्वं स्थावरजङ्गमं क्षेत्रक्षेत्रज्ञसंयोगात् तद्विद्धि भरतर्षभा समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं विनश्यत्स्व विनश्यन्तं यः पश्यति स पश्यति समं पश्यन् हि सर्वत्र समवस्थितमेश्वरं न हि नस्त्वात्मनात्मानं ततो याति परां गतिं प्रकृत्यैव च कर्माणि क्रियमाणानि सर्वशः यः पश्यति तथात्मानम् अकर्तारं स पश्यति यथा भूतपृथग्भावम् एकस्थमनुपश्यति तत एव च विस्तारं ब्रह्म सम्पद्यते तदा अनादित्वात् निर्गुणत्वात् परमात्मायमव्ययः शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते यथा सर्वगतं सौक्ष्म्यात् आकाशं नोपलिप्यते सर्वत्रावस्थितो देहे तथात्मानोपलिप्यते यथा प्रकाशयत्येकः कृष्णं लोकमिमं रविः क्षेत्रं क्षेत्री तथा कृत्स्नं प्रकाशयति भारत क्षेत्र क्षेत्रज्ञयोरेवम् अन्तरं ज्ञानचक्षुषा भूतप्रकृतिमोक्षं च ये विदुर्यान्ति ते परम् ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे क्षेत्र क्षेत्रज्ञ विभाग योगो नाम हरे कृष्ण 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 हरे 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 राम हरे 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 राम हरे राम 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 हरे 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 कृष्ण कृष्ण हरे हरे राम हरे राम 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 हरे हरे कृष्ण कृष्ण हरे हरे राम हरे राम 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 हरे हरे कृष्ण। ओम श्री परमात्मने नमः। अथ चतुर्दशोऽध्यायः गुणत्रय विभाग योगः। श्री भगवानुवाच परं भूयः प्रवक्ष्यामि ज्ञानानां ज्ञानमुत्तमं यज्ञात्वा मुनयः सर्वे परां सिद्धिमितो गताः। इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागताः
सर्गेऽपि नोपजायन्ते प्रलये न व्यथन्ति च मम योनिर्महद् ब्रह्म तस्मिन् गर्भं ददाम्यहं सम्भवः सर्वभूतानां ततो भवति भारत सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्ति याः तासां ब्रह्म महद्योनिः अहं बीजप्रदः पिता सत्वं रजस्तममिति गुणाः प्रकृतिसम्भवाः निबध्नन्ति महाबाहो देहे देहिनमव्ययम् तत्र सत्वं निर्मलत्वात् प्रकाशकमनायमयम् सुखसङ्गेन बध्नाति ज्ञानसङ्गेन चानघ रजो रागात्मकं विद्धि तृष्णासङ्गसमुद्भवम् तन्निबध्नाति कौन्तेय कर्मसङ्गेन देहिनम् तमस्त्वज्ञानजं विद्धि मोहनं सर्वदेहिनां प्रमादालस्य निद्राभिः तन्निबध्नाति भारत सत्वं सुखे संजयति रजः कर्माणि भारत ज्ञानमावृत्य तु तमः प्रमादे संजयत्युत रजस्तमश्चाभिभूयः सत्वं भवति भारत रजः सत्वं तमश्चैव तमः सत्वं रजस्तथा सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते ज्ञानं यदा तदा विद्यात् विवृद्धं सत्वमित्युत लोभः प्रवृत्तिरारम्भः कर्मणामशमः स्पृहा रजस्येतानि जायन्ते विवृद्धे भरतर्षभ अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च तमस्येतानि जायन्ते विवृद्धे कुरु नन्दन यदा सत्त्वे प्रवृद्धे तु प्रलयं यान्ति देहभृत् तदोत्तमविदां लोकान् अमलान् प्रतिपद्यते रजसी प्रलयं गत्वा कर्मसङ्गिषु जायते तथा प्रलीनस्तमसि मूढयोनिषु जायते कर्मणः सुकृतस्याहुः सात्विकं निर्मलं फलं रजसस्तु फलं दुःखम् अज्ञानं तमसः फलं सत्त्वात् संजायते ज्ञानं रजसो लोभ एव च प्रमादमोहौ तमसः भवतो ज्ञानमेव च ऊर्ध्वं गच्छन्ति सत्त्वस्थाः मध्ये तिष्ठन्ति राजसाः जगन्यगुणवृत्तिस्थाः अधो गच्छन्ति तामसाः नान्यं गुणेभ्यः कर्तारं यदा दृष्टानुपश्यति गुणेभ्यश्च परं वेत्ति मद्भावासोऽधिगच्छति गुणानेतानतीत्यत्रीन् देहि देहसमुद्भवान् जन्म मृत्युजरा दुःखैः विमुक्तो मृतमश्नुते अर्जुन उवाच कैलिङ्गैस्त्रीन् गुणानेतान् अतीतो भवति प्रभो किमाचारः कथं चैतान् त्रिगुणानतिवर्तते श्रीभगवानुवाच प्रकाशं च प्रवृत्तिं च मोह एव च पाण्डव न द्वेष्टि सम्प्रवृत्तानि न विवृत्तानि काङ्क्षति उदासीनवदासीनः गुणैर्यो न विचाल्यते गुणा वर्तन्त इत्येव योऽवतिष्ठति नेङ्गते समदुःखसुखस्वस्थः समलोष्टाश्मकाञ्चनः तुल्यप्रिया प्रियो धीरः तुल्यनिन्दात्मसंस्तुतिः मानापमानयो तुल्यः तुल्यमित्रादिपक्षयोः सर्वारम्भपरित्यागी गुणातीतः स उच्यते मां च यो व्यभिचारेण भक्तियोगेन सेवते स गुणान् समतीत्यैतान् ब्रह्मभूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाहम् अमृतस्याव्ययस्य च शाश्वतस्य च धर्मस्य सुखस्य यैकान्तिकस्य च ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे गुणत्रय विभाग योगो नाम चतुर्दशोऽध्यायः। हरे कृष्ण हरे हरे राम हरे राम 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 हरे हरे हरे। जय श्री कृष्ण। ओम श्री परमात्मने Mataji, we cannot hear you. Hare Krishna. Suma Mataji. Hare Krishna, Suma Mataji. Hare Krishna, Mataji, you are not audible. Suma Mataji.
She's not able to hear us. Yes. Hare Mataji, Krishna, you are not Soma audible. You Mataji. start. She can't. She's unmuted. But Hare Krishna, Mataji. She can't hear me. yeah, Mataji, you start then. she's reading something. Looks doesn't look nice. Soma Mataji, can you hear me? No, Mataji, she's not audible. She's Soma not Mataji. audible. No, yeah. Take it up, Mataji. Yes, yes, Mataji, sure. Hare Krishna. Om Shri Paramatmane Namaha. Atah Panchadashodhyayah. Shri Bhagavan Uvacha. Urdhvamulam Madashakam Ashvatham Prahuravyayam. Chandamsi Yasya Parnani Yastam Veda Savedavid. Adashchodvam Prasrutascha Shakah. Gunapravriddha Vishaya Pravalaha. अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपम् अस्येह तदुपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत्परिमार्गितव्यम् यस्मिन् गता न निवर्तन्ते भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्ति प्रसृता पुराणी निर्माणमोहाजितसङ्गदोषाः अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्तसुखदुःखसंज्ञैः गच्छन्त्यमूढा पदमव्ययं तत् न तद्भासयते सूर्यः न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममैवांशो जीवलोके जीवभूतः सनातनः मनःषष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यद्वाप्नोति युत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात् श्रोत्रं चक्षुस्पृशनं च रसनं ग्रहणम् एव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽपि अकृतात्मनः नैनं पश्यन्त्यचेतसः यदादित्यगतं तेजः जगद्भासयतेऽखिलं यच्चन्द्रांसि यच्चाग्नौ तत्तेजो विधिमामकं गामाविश्य च भूतानि धारयाम्यहमोजसा उष्णामि चौतशित् सर्वाः सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देह आश्रितः प्राणसमायुक्तः पच्यामन्नं चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्टः मत्स्मृतिर्ज्ञानम् अपोहनं च वेदैश्च सर्वैरहमेव वेद्यः
वेदान्तकृद्वेद विद्येव चाहम् द्वाविमौ पुरुषस्लोके क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमः पुरुषः त्वन्यः परमात्मेत्युदाहृतः यो लोकत्रयम् आविश्य बिभ्रहत्यव्यय ईश्वरः यस्माक्षरम् अतीतोऽहम् अक्षरादपि चोत्तमः अतोऽस्मि लोकवेदे च प्रथितः पुरुषोत्तमः यो माम् एवम् असम्मूढः जानाति पुरुषोत्तमम् स सर्वविद् भजति माम् सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदम् उक्तं मया नघ एतद् बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत। ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे पुरुषोत्तम योगो नाम पंचदशोऽध्यायः। हरे कृष्ण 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 हरे हरे राम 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 हरे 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 कृष्ण हरे कृष्ण राम हरे राम हरे राम राम हरे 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 राम हरे राम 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 कृष्ण हरे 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 राम हरे राम राम हरे हरे। चैप्टर 16 लक्ष्मी माता जी प्लीज ज्वाइन। लक्ष्मी माता जी अनम्यूट Please raise कीजिए। your hands. चेयर्स रेस माता जी स्टार्ट माता जी। ಅದೇ ಶಾರದಾ ಶೆಟ್ಟಿ ಮನೆ ಮೈತ್ರಿಗೆ ಈಗ ಹೊಸದಾಗ ಅಲ್ಲಿಗೆ ಬಂದಿದ್ದಾರೆ ಇವ್ರದ್ದು ಅವ್ರಿಲ್ಲ ಈಗ ಮತ್ತೆ ವಾಸುದೇವ ಹೆಸರು ಬರ್ತಾರೆ. Lakshmi Mata ji, unmute please. हरे कृष्ण माता जी। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम श्री कृष्ण परमात्मने नमः। अथ षोडशोऽध्यायः दैवासुर संपद्विभाग योगः। श्री भगवान् उवाच अभयं सत्त्वसंशुद्धिः ज्ञानयोगव्यवस्थितिः दानं दमश्च यज्ञश्च स्वाध्यायस्तपार्जवम् अहिंसा सत्यमक्रोधः त्यागः शान्तिरपैशुनं दया भूतेष्वलोलुप्त्वं मार्धवं ह्रीरचापलम् तेजक्षमा धृतिः शौचम् अद्रोहो नातिमानिता भवन्ति सम्पदं दैवीम् अभिजातस्य भारत दम्भो दर्पोऽभिमानस्य क्रोधः पारुष्यमेव च अज्ञानं चाभिजातस्य पार्थ सम्पदमासुरीम् दैवी सम्पद्विमोक्षाय निबन्धाय सुरीमता मासु च सम्पदं दैवीम् अभिजातोऽसि पाण्डव द्वौ भूतस्वर्गो लोकेऽस्मिन् दैव आसुर एव च दैवो विस्तरशः प्रोक्तः आसुरं पार्थ मे शृणु प्रवृत्तिं च निवृत्तिं च जनान विदुरासुराः न शौचं नापि चाचारो न सत्यं तेषु विद्यते असत्यमप्रतिष्ठं ते जगदाहुरमीश्वरम् अपरस्पर सम्भूतं किमन्यत् कामहैतुकम् एतां दृष्टिमवष्टभ्य नष्टात्मानोऽल्पबुद्धयः प्रभवन्त्युग्रकर्माणः क्षयाय जगतो हिताः काममाश्रित्य दुष्पूरं दम्भमानमदान्विताः मोहात् गृहीत्वा सद्ग्राहान् प्रवर्तन्ते शुचिव्रताः चिन्तामपरिमेयां च प्रलयान्तामुपाश्रिताः कामोपभोगपरमाः एतावदिति निश्चिताः आशापाशशतैर्बद्धाः कामक्रोधपरायणाः ईहन्ते कामभोगार्थम् अन्यायेनार्थसञ्चयान् इदमद्य मया लब्धम्
इमं प्राप्स्ये मनोरथम् इदमस्तीदमपि मे भविष्यति पुनर्धनम् असौ मया हतः शत्रुः हनिष्ये चापरानपि ईश्वरोऽहमहं भोगी सिद्धोऽहं बलवान् सुखी आढ्योऽपि जनवानस्मि कोऽन्योऽस्ति सदृशो मया यक्ष्ये दास्यामि मोदिष्य इत्यज्ञानविमोहिताः अनेकचित्तविभ्रान्ताः मोहजालसमावृताः प्रसक्ताः कामभोगेषु पतन्ति नरकेषु च आत्मसम्भावितास्तब्धा धनमानमदान्विताः यजन्ते नाम यज्ञैस्ते दम्भेनाविधिपूर्वकम् अहंकारं बलं दर्पं कामं क्रोधं च संश्रिताः मामात्मपरदेहेषु तद्विषं तोऽभ्यसूयकाः तानहं द्विषतः क्रूरान् संसारेषु नराधमान् क्षिपाम्यजस्रम् अशुभान् आसुरेष्वेव योनिषु आसुरीं योनिमापन्ना मूढा जन्मनि जन्मनि मामप्राप्यैव कौन्तेय ततो यान्त्यधमां गतिम् त्रिविधं नरकस्येधं द्वारं नाशनमात्मनः कामः क्रोधस्तथा लोभः तस्मादेतत्रयं त्यजेत् एतैर्विमुक्तः कौन्तेय तमोद्वारैत्रिभिर्नरः आचरत्यात्मनः श्रेयः ततो यान्ति परां गतिम् यः शास्त्रं विधिमुत्सृज्य वर्तते कामकारतः न स सिद्धिमवाप्नोति न सुखं न परां गतिम् तस्माच्चास्त्रं प्रमाणं ते कार्याकार्यव्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहार्हसि ओं तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे दैवासुरसम्पद्विभागयोगो नाम षोडशोऽध्यायः। हरे राम हरे राम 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 हरे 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 राम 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 हरे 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 राम हरे राम राम हरे हरे कृष्णा माता जी। ओम श्री परमात्मने नमः। अध सप्तदशोऽध्यायः। अर्जुन उवाच ये शास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विताः तेषां निष्ठा दुःखा कृष्ण सत्त्वमहोरजस्तमः। श्रीभगवानुवाच त्रिविधा भवति श्रद्धा देहिनां सा स्वभावज सात्विकी राजसी सैव तामसी सेदिसां शृणु सत्त्वानुरूप सर्वस्य श्रद्धा भवति भारत। श्रद्धामयोऽयं पुरुषः यो यश्रद्धा स एव सः। यजन्ते सात्विका देवान् यक्षरक्षांसि राजसाः प्रेतान् भूतगणां चान्ये यजन्ते तामसा जनाः। अशास्त्रविहितं घोरं दप्यन्ते ये तपो जनाः दम्भाहंकार संयुक्ताः कामरागफलान्विताः कर्षयन्त शरीरस्थं बुधग्राममसेतसः मांसैवान्त शरीरस्थं तान् विद्यासुरनिश्चयान् आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रियः। यज्ञस्तपस्तथा दानं देशां पेतमिमं शृणु आयुस्सत्त्वबलारोग्य सुखप्रीतिविवर्धनाः रस्या स्निग्धा स्थिरा हृतायाः आहारा सात्विकप्रियाः कट्वं ललवणात्युक्षणा दीक्षणा वृक्षविविधाहिनाः आहार राजसस्येष्टा दुःखशोकामयप्रताः यथा यामं कतरसं भूतिपर्युक्षितं सयत् उच्छिष्टमपि सामेत्यं भोजनं तामसप्रियम् अपलाकाङ्क्षिभिर्यज्ञः विधिदृष्टो य युज्यते यष्टव्यमेवेति मनः
समादाय स सात्विकाः अपि सान्तयतु बलं तं पार्थमभिचैव यत् युज्यते परदश्रेष्ठ दं यज्ञं वित्ति राजसं वितहीनमसृष्टानं मन्त्रहीनमदक्षिणं श्रद्धाविरहितं यज्ञं तामसं परिशक्षते देवद्विजगुरुप्रज्ञ पूजनं शौषमाजवं ब्रह्मचर्यमहिंसा शारीरं तव उच्यते अनुद्वेगकरं वाक्यं सत्यं प्रियहितं च यत् स्वाध्यायाभ्यसनं चैव वाङ्मयं तव उच्यते मनःप्रसाद संयुक्तं मौनमात्मविनिग्रहः भावसंसुत्तित्रियोदेत् तपो मानसमुच्यते श्रद्धया परया दप्तं तपस्तत्त्रिविधं नरैः अपलाकाङ्क्षिभिर्युक्तैः सात्विकं परिशक्षते सत्कारमना पूजार्थं तपोतम्बेन सैव यत् क्रियते ततिह प्रोक्तं राजसं सलमध्रुवम् मूढक्रोहणात्मनो यत् पीठाय क्रियते तपः परद्योत्साधनार्थं वा तत्तामसमुदाहृतं तातव्यमिति यत्तानं दीयतेऽनुपकारिणे देशे काले च पात्रे च तत्तानं सात्विकं स्मृतं यत्तु प्रत्युपकारार्थं फलमुद्दिश्य वा पुनः दीयते च परिक्लिष्टं तत्तानं राजसं स्मृतम् अतेष काले यत्तानम् अपात्रेभ्यश्च दीयते असत्कृतमवज्ञातं तत्तामसमुदाहृतम् ॐ तत्सदिति निर्देह ब्रह्मणस्त्रिविधसंवृतः ब्रह्मणास्तेन वेदाश्च यज्ञा च विहिता पुरा तस्मादो मित्युदाहृत्य यज्ञार्णतपक्रियाः प्रवर्तन्ने विधानोक्ताः सततं ब्रह्मवादिनां तदित्यनभिसन्ताय बलं यज्ञतपक्रियाः दानक्रियाश्च विविधाः क्रियन्ते मोक्षकाङ्क्षिभिः सद्भावे साधुभावे च सदित्येतत् प्रयुज्यते प्रशस्ते कर्मणि तथा सच्चप्ता पार्थयुज्यते यज्ञे तपसि दाने च तदिचोच्यते कर्म चैव तदर्थीयं स्थितित्येवापि दीयते अश्रद्धया हुतं तत्तं तपस्तप्तं कृतं च यत् असतियुज्यते पार्थ न स तत्प्रेत्य नो ह्यः ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्री कृष्णार्जुन संवादे श्रद्धाद्र विभागयोः नाम सप्तदशोऽध्यायः। हरे कृष्ण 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 हरे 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 राम हरे राम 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 हरे राम हरे कृष्ण हरे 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 राम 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 हरे हरे राम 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 हरे कृष्णा माता जी। ओम नमो भगवते वासुदेवाय। ओम श्री कृष्ण परमात्मने नमः। अथ अष्टादशोऽध्यायः मोक्ष संन्यास योगः। अर्जुन उवाच संन्यासस्य महाबाहो तत्त्वमिच्छामि वेदितम् त्यागस्य च हृषीकेश पृथक् केशिनिषूदन। श्रीभगवानुवाच काम्यानां कर्मणां न्यासं संन्यासं कवयो विदुः सर्वकर्मफलत्यागं प्रागुस्त्यागं विचक्षणाः। त्याज्यं दोषवदित्येके
कर्म प्राहुर्मनीषिणः यज्ञदानतपः कर्म न त्याज्यमिति च परे निश्चयं शृणु मे तत्र त्यागे भरतसत्तमा त्यागो हि पुरुषव्याख्या त्रिविधः सम्प्रकीर्तितः यज्ञदानतपः कर्म न त्याज्यं कार्यमेव तत् यज्ञोदानं तपश्चैव पावनानि मनीषिणाम् एतान्यपि तु कर्माणि सङ्गं त्यक्त्वा फलानि च कर्तव्यानीति मे पार्थ निश्चितं मदमुत्तमम् नियतस्य तु सन्न्यासः कर्मणो नोपपद्यते मोहात् तस्य परित्यागः तामसः परिकीर्तितः दुःखमित्येव यत्कर्म कायक्लेशभयात् त्यजेत् सकृत्वा राजसं त्यागं नैव त्यागफलं लभेत् कार्यमित्येव यत्कर्म नियतं क्रियते अर्जुन संगं त्यक्त्वा फलं चैव सत्यागः सात्विको मतः न द्वेष्ट्य कुशलं कर्म कुशलेनानुषज्यते त्यागी सत्त्वसमाविष्टो मेधावी छिन्न संशयः न हि देहभृता शक्यं त्यक्तं कर्माण्यशेषतः यस्तु कर्मफलत्यागी सत्यागीत्यभिधीयते अनिष्टमिष्टं मिश्रं च त्रिविधं कर्मणः फलं भवत्यत्यागिनां प्रेत्य न तु सन्न्यासिनां क्वचित् पञ्चैतानि महाबाहो कारणानि निबोध मे सांख्ये कृतान्ते प्रोक्तानि सिद्धये सर्वकर्मणाम् अधिष्ठानं तथा कर्ता करणं च पृथग्विधम् विविधाश्च पृथक् चेष्टाः दैवं चैव प्रपञ्चमम् शरीरवाङ्मनोभिर्यत् कर्म प्रारभते नरः न्यायं वा विपरीतं वा पञ्चैते तस्य हेतवः तत्रैवं सति कर्तारम् आत्मानं केवलं तु यः पश्यत्यहृतबुद्धित्वात् न स पश्यति दुर्मतिः यस्य नाहकृतो भावो बुद्धिर्यस्य न लिप्यते हत्वापि स इमान् लोकान् न हन्ति न निबध्यते ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्म चोदना करणं कर्म कर्तेति त्रिविधा कर्म संग्रहः ज्ञानं कर्म च कर्ता च त्रिधैव गुणभेदतः प्रोच्यते गुणसङ्ख्याने यथावत् शृणुतान्यपि सर्वभूतेषु येनैकं भावमव्ययमीक्षते अविभक्तं विभक्तेषु तज्ज्ञानं विद्धि सात्विकम् पृथक्तेन तु यज्ञानं नानाभावान् पृथग्विधान् वेति सर्वेषु भूतेषु तज्ज्ञानं विद्धि राजसं
यत्तु कृष्णवदे कस्मिन् कार्ये सक्तमहैतुकम् अदत्त्वार्थवदल्पं च तत्तामसमुदाहृतं नियतं सङ्गरहितम् अरागद्वेषतः अफलप्रेप्सुना कर्म यत्तः सात्विकमुच्यते यत्तु कामेप्सुना कर्म साहंकारेण वा पुनः क्रियते बहुलायासं तद्राजसमुदाहृतम् अनुबन्धं क्षयं हिंसाम् अनवेक्ष्य च पौरुषम् मोहादारभ्यते कर्म यत्तमसमुच्यते मुक्तसङ्गो नहं वादी धृत्युत्साहसमन्वितः सिद्ध्यसिद्ध्योर्निर्विकारः कर्ता सात्विक उच्यते रागी कर्मफलप्रेप्सुः लुब्धो हिंसात्मको शुचिः हर्षशोकान्वितकर्ता राजसः परिकीर्तितः अयुक्तप्राकृतस्तब्धः शठो नैष्कृतिको लसः विषादी दीर्घसूत्री च कर्ता तामस उच्यते बुद्धिर्भेदं हृदेश्चैव गुणतस्त्रिविधं शृणु प्रोच्यमानमशेषेण पृथक्तेन धनञ्जय प्रवृत्तिं च निवृत्तिं च कार्याकार्ये फयाफये बन्धं मोक्षं च या वेत्ति बुद्धि सा पार्थ सात्विकी यया धर्ममधर्मं च कार्यं च कार्यमेव च अयथावत् प्रजानाति बुद्धि सा पार्थ राजसी अधर्मं धर्ममिति या मन्यते तमसा वृतां सर्वार्थान् विपरीतांश्च बुद्धि सा पार्थ तामसी धृत्या यया धारयते मनः प्राणेन्द्रियक्रियाः योगेनाव्यभिचारिण्या धृतिः सा पार्थ सात्विकी यया धर्मकामार्थान् धृत्या धारयते अर्जुन प्रसंगेन फलाकांक्षी धृतिः सा पार्थ राजसी यया स्वप्नं भयं शोकं विषादं मदमेव च न विमुञ्चति दुर्मेधा धृतिः सा पार्थ तामसी सुखं तिदानीं त्रिविधं शृणु मे भरतर्षभ अभ्यासाद्रमदे यत्र दुःखान्तं च निगच्छति यत्तदग्रे विषमिव परिणामे अमृतोपमम् तत्सुखं सात्विकं प्रोक्तम् आत्मबुद्धिप्रसादजं विषयेन्द्रियसंयोगात् यत्तदग्रे अमृतोपमं परिणामे विषमिव तत्सुखं राजसंस्मृतम् यदग्रे चानुबन्धे च सुखं मोहनमात्मनः निद्रालस्य प्रमादोत्थं तत्तामसमुदाहृतम् न तदस्ति पृथिव्यां वा दिवि देवेषु वा पुनः सत्त्वं प्रकृतिजैर्मुक्तं
यतेभिः स्यात्रिभिर्गुणैः ब्राह्मणक्षत्रियविशां शूद्राणां च परन्तप कर्माणि प्रविभक्तानि स्वभावप्रभवैर्गुणैः शमोदमस्तपः शौचं शान्तिरार्जवमेव च ज्ञानं विज्ञानमास्तिक्यं ब्रह्मकर्म स्वभावजं शौर्यं तेजो धृतिर्दाक्ष्यं युद्धे चाप्यपलायनं दानमीश्वरः भावश्च क्षात्रं कर्म स्वभावजं कृषिगौरक्ष्य वाणिज्यं वैश्यकर्म स्वभावजं परिचर्यात्मकं कर्म शूद्रस्यापि स्वभावजं शेष्ये कर्मण्यभिरतः संसिद्धिं लभते नरः स्वकर्मनिरतः सिद्धिं यदा विन्दति तच्छृणु यथा प्रवृत्तिर्भूतानां येन सर्वमिदं ततं स्वकर्मणां तम् अभ्यर्च्य सिद्धिं विन्दति मानवः श्रेयान् स्वधर्मो विगुणः परधर्मः सुनुष्ठितात् स्वभावनियतं कर्म कुर्वन्नाप्नोति किल्बिषम् सहजं कर्म कौन्तेय सदोषमपि न त्यजेत् सर्वारम्भा हि दोषेण धूमेनाग्निरिवावृताः असक्तबुद्धि सर्वत्र जिदात्मा विगतस्पृहः नैष्कर्म्यसिद्धिं परमां संन्यासेनाधिगच्छति सिद्धिं प्राप्तो यथा ब्रह्म तथाप्नोति निबोध मे समासेनैव कौन्तेय निष्ठा ज्ञानस्य या परा बुद्ध्या विशुद्धया युक्तः धृत्यात्मानं नियम्य च शब्दादीन् विषयान् त्यक्त्वा रागदेशौ विदस्य च विविक्तसेवी लक्ष्वासि यदवाकाय मानसः ध्यानयोगपरो नित्यं वैराग्यं समुपाश्रितः अहङ्कारं बलं दर्पं कामं क्रोधं परिग्रहं विमुच्य निर्ममः शान्तो ब्रह्मभूयाय कल्पते ब्रह्मभूत प्रसन्नात्मा न शोचति न काङ्क्षति समः सर्वेषु भूतेषु मद्भक्तिं लभते परां भक्त्या मामभिजानाति यावान् यश्चास्मि तत्त्वतः ततो मां तत्ततो ज्ञात्वा विशते तदनन्तरं सर्वकर्माण्यभिसदा कुर्वाणो मद्व्यपाश्रयः मत्प्रसादादवाप्नोति शाश्वतं पदमव्ययम् चेतसा सर्वकर्माणि मयि सन्न्यस्य मत्परः बुद्धियोगमुपाश्रित्य मच्चित्तः सततं भव मच्चित्तः सर्वदुर्गाणि मत्प्रसादात् तरिष्यसि अथ चेत्त्वमहङ्कारात् न श्रोष्यसि विनक्ष्यसि यदहङ्कारमाश्रित्य
नयोस्य इति मन्यसे मिथ्यैष व्यवसायस्ते प्रकृतिस्त्वं नियोक्ष्यति स्वभावजेन कौन्तेय निबद्धस्येन कर्मणा कर्तुं नेच्छसि यन्मोहात् करिष्यस्य वशोऽपि तत् ईश्वरः सर्वभूतानां हृद्देशे अर्जुन तिष्ठति रामयन् सर्वभूतानि यन्त्रारूढानि मायया तमेव शरणं गच्छ सर्वभावेन भारत तत्प्रसादात् परां शान्तिं स्थानं प्राप्स्यसि शाश्वतम् इति ते ज्ञानमाख्यातम् गुह्यात् गुह्यतरं मया विमृश्यैतदशेषेण यथेच्छसि तथा कुरु सर्वगुह्यतमं भूयः शृणु मे परमं वचः इष्टोऽसि मे दृढमिति ततो वक्ष्यामि ते हितम् मन्मनः भव मद्भक्तो मद्याजी मां नमस्कुरु मामे वैष्यसि सत्यं ते प्रतिजाने प्रियोऽसि मे सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः इदं तेन तपस्काय नाभक्ताय कदाचन न च शुश्रूषवे वाच्यं न च मां योऽभ्यसूयति य इमं परमं गुह्यं मद्भक्तेष्वभिदास्यति भक्तिं मयि परां कृत्वा मामे वैष्यत्य संशयः न च तस्मान् मनुष्येषु कश्चिन्मे प्रियकृत्तमः भविता न च मे तस्मात् अन्यप्रियतरो भुवि अध्येष्यते च य इमं धर्म्यं संवादमावयोः ज्ञानयज्ञेन तेनाहम् इष्टस्यामिति मे मतिः श्रद्धावाननसूयश्च शृणुयादपि यो नरः सोऽपि मुक्तशुभान् लोकान् प्राप्नुयात् पुण्यकर्मणां कच्चिदेतच्छ्रुतं पार्थ त्वयैकाग्रेण चेतसा कच्चिदज्ञानसम्मोहः प्रनष्टस्ते धनञ्जय अर्जुन उवाच नष्टो मोहस्मृतिर्लब्धः त्वत्प्रसादान्मयाच्युत स्थितोऽस्मि गतसन्देहः करिष्ये वचनं तव सञ्जय उवाच इत्यहं वासुदेवस्य पार्थस्य च महात्मनः संवादमिममश्रौषम् अद्भुतं व्योमहर्षणम् व्यासप्रसादाच्छ्रुतवान् एतद् गुह्यमहं परं योगं योगेश्वरात् कृष्णात् साक्षात् कथयतः स्वयं राजन् संस्मृत्य संवादमिममद्भुतं
केशवार्जुनयो पुण्यं हृष्यामि च मुहुर्मुहुः तच्च संस्मृत्य रूपमत्यद्भुतं हरेः विस्मयो मे महान् राजन् हृष्यामि च पुनः पुनः यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतेर्ध्रुवा नीतिर्मतिर्मम यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतेर्ध्रुवा नीतिर्मतिर्मम ॐ तत्सद् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे मोक्षसंन्यासयोगो नाम अष्टादशोऽध्यायः। हरे कृष्ण हरे कृष्ण हरे राम हरे राम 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 हरे हरे राम हरे राम हरे हरे राम राम हरे राम हरे कृष्ण कृष्ण हरे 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 राम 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 हरे हरे कृष्ण हरे कृष्ण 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 हरे हरे राम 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 हरे हरे राम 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 हरे राम हरे राम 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 हरे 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 राम हरे राम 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 हरे राम हरे राम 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 हरे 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 राम हरे Everyone, thanks for your active participation in Bhagavad Gita Shloka recitation. I am thankful to ISKCON Mangaluru, to also Dandavat Pranam to Namanishta Prabhuji, and also all the devotees and all the Prabhujis and Matajis who has taken pains to carry out this session. And we'll end this session by praying Hare Krishna 3 times to the Lord, and may Lord bestow His blessings on us on this Ekadashi day. Hari Bol, Hari Govinda, Hari Radhe, Sri Radhe, Sri Radhe. So we'll unmute and we'll start 3 times. We'll chant Hare Krishna. Hare Krishna, Hare Krishna, Hare Krishna Krishna Hare Hare Krishna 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 Hare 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 Rama Hare Rama Hare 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 Krishna Krishna Hare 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 Rama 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 Hare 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 Rama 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 Hare Hare. Hare Rama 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 Hare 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 Rama Krishna Rama Hare Rama Hare Rama Hare Krishna Krishna Hare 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 Rama Hare Rama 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 Hare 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 Krishna Krishna Hare Krishna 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 Hare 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 Rama Hare Rama Rama Hare Hare Krishna Hare Hare Rama Krishna Hare Krishna Krishna Hare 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 Rama Hare Hare Rama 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 Hare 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 Krishna Krishna Hare Hare Rama Hare Rama Krishna Hare Krishna Hare Hare Rama Hare Rama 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 Hare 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 Krishna Prabhuji Hare Dandavat Krishna Hare Hare Rama Hare Rama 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 Hare Hare Krishna Hare Krishna Krishna Hare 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 Rama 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 Hare Rama Hare Rama Hare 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 Rama Hare Krishna Krishna Hare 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 Rama Krishna Hare Hare Rama Krishna Rama Rama Hare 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 Rama Hare Rama Rama Hare Rama Krishna Krishna Hare Krishna Krishna Hare Hare Krishna Krishna Hare Rama Hare Hare Rama Hare Rama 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 Hare Rama Hare Rama Hare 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 Krishna Hare Hare Krishna Hare Krishna Krishna Hare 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 Rama Hare Rama Rama Hare Rama Rama Hare Rama Hare Rama Hare Krishna Hare Hare Krishna Krishna Hare Krishna Rama Hare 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 Rama Rama Hare Rama Hare Rama Hare Rama Rama Krishna Hare Krishna Hare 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 Rama Hare Rama Rama Krishna Rama Hare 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 Krishna Rama Hare Hare Rama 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 Hare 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 Rama Hare Rama Krishna Rama Hare Rama Krishna Hare Krishna Hare
Krishna Hare Krishna Krishna Hare Rama Hare Rama Hare Hare Rama Rama Krishna Hare Krishna Hare Krishna Krishna Hare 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 Rama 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 Hare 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 Krishna Krishna Hare Krishna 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 Hare Hare Rama Hare Rama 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 Hare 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 Krishna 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 Hare Krishna, everyone. Thank you, devotees, for joining today's session of Bhagavad Gita chanting on Ekadashi. And once again, on behalf of Sri Sri Radha Govinda Temple, I thank you all for your active participation and look forward to another wonderful journey again next Ekadashi. So Hare Krishna one and all. And I'll end the session now here with all your permission. Thank you.